श्री यतिराजाय विवेकानंद सूरये सच्चित् सुख स्वरूपाय स्वामिने वासुदेवं रमाकान्तं नत्वा लौगाक्षिभास्करः कुरुते जैमिनि नये प्रवेशाय अर्थसंग्रहम्। प्रायेण श्रुत्या विनियोगः अस्माभिः निरूपितः। अंगत्व विषये उक्तम्। विभक्तिश्रुत्या अंगत्वं कथं ज्ञायते, एकाभिधानश्रुत्या कथं ज्ञायते, एकपदश्रुत्या च कथं ज्ञायते इत्येतत् सर्वं निरूपितम्। तत्र अयं कश्चन अंशः अवधेयः। अंगत्वं द्विविधं व्यवह्रियते, मुख्यं भाक्तं च। मुख्यम् अंगत्वं, भाक्तम् अंगत्वम्। भाक्तं नाम अमुख्यम् इत्यर्थः। एवञ्च मुख्यम् अमुख्यम् इति, अमुख्यमेव भाक्तम् इत्यपि उच्यते। तत्र दध्ना जुहोति इत्यादि स्थले तृतीया विभक्त्या दध्नः होमं प्रति अंगत्वं यदुच्यते तत् मुख्यम् अंगत्वम्। तत्र कथं ज्ञायते मुख्यमंगत्वं वा न वा इति? परोद्देश प्रवृत्त पुरुषकृति कारकतया विहितत्वम् इत्येतादृशं यत् अंगत्वलक्षणमस्ति तस्य समन्वयो भवति चेत् तत् मुख्यमंगत्वम्। परन्तु एतस्य लक्षणस्य समन्वयो नास्ति, तथापि अंगत्वेन व्यवहारः कुत्रचित् क्रियते। तादृशस्थले भाक्तम् अंगत्वम् इति व्यवहारः। यथा इदानीम् एकपदश्रुत्या एकाभिधानश्रुत्या इत्यादिकम् उक्तं खलु। एकपदश्रुतिः एकाभिधानश्रुतिः इत्यादिकं केवलम् अन्वयविषये प्रमाणत्वेन उदाह्रियते। एकत्वं पुंस्त्वम् एतद्वयं कारके अन्वयति, तस्मात् कारकाङ्गम् इति उच्यते। तत्र मुख्यम् अंगत्वं न, यतोहि कारकोद्देशेन प्रवृत्त पुरुषकृति कारकतया विहितत्वम् इति लक्षणं तत्र न समन्वयति। तथापि अंगत्व व्यवहारः इत्युक्ते यत् यत्र अन्वयति तत् तस्य अंगम् इति कश्चन व्यवहारः। तत्रैव इदं सर्वम् उपयुज्यते। समानाभिधानश्रुतिः, समानपदश्रुतिः इत्यादिकम्। शाब्दी भावना आर्थी भावनायाम् अन्वयति। तत्र आर्थी भावनायाः अंगं शाब्दी भावना इत्यादि व्यवहारः। एतत् सर्वं भाक्तम् अंगत्वम् आदाय इति अवगन्तव्यम्। तत्रैव एतादृश एकपदश्रुतिः एकाभिधानश्रुतिः इत्यादिकम् उपयुज्यते। एकस्मिन् पदे प्रकृति प्रत्यय समुदाय रूपे पदे प्रकृत्यर्थ प्रत्ययार्थयोः अन्वयः यदा वक्तव्यः तत्र एकपदश्रुतिः प्रमाणम् इत्युच्यते। एकस्मिन्नेव अभिधाने इत्युक्ते प्रकृति प्रत्यय विभागोऽपि नास्ति, प्रत्यय एव कश्चन वर्तते। तस्यैव एकस्यैव शब्दस्य
अर्थद्वयं परस्परं यदा अन्वेति तत्र एकाभिधानश्रुतिः प्रमाणम् इति उच्यते। एवं रीत्या तत्र तत्र व्यवहाराः अवगन्तव्याः इत्येतावन्मात्रम् इदानीं संक्षेपेण उच्यते। विभक्तिश्रुत्या कुत्र कुत्र विनियोगो भवति इति प्रायेण प्रदर्शितम्। सर्वासां विभक्तीनां श्रुतित्वव्यवहारो नास्ति। यथा षष्ठी विभक्तिः वर्तते, षष्ठी विभक्त्याः श्रुतित्वव्यवहारो नास्ति। किमर्थं नास्ति इति चेत् षष्ठी न कारकविभक्तिः। कारकत्वेन विहितत्वं किल अङ्गत्वं। तर्हि कारकम् उपस्थापयति यः शब्दः तस्यैव श्रुतित्वव्यवहारः इष्यते। श्रुतिः इति व्यवहारः इष्यते। विनियोजकश्रुतिः इति व्यवहारः इष्यते। षष्ठी विभक्तिस्तु कारकं न उपस्थापयति किन्तु सम्बन्धसामान्यम् उपस्थापयति षष्ठी शेषे इति विधानात्। तस्मात् षष्ठी विभक्त्या अङ्गत्वज्ञानम् इति तु न उच्यते। तत्र श्रुत्या विनियोगः इति व्यवहारो नास्ति। अन्यस्य सर्वस्य प्रायेण वक्तुं शक्यते। मैत्रावरुणाय दण्डं प्रयच्छति, चतुर्थी श्रुतिः। एवमेव सर्वस्यापि लभ्यते। इतः परम् अग्रे गच्छामि। न च अपूर्वायास्तस्याः कथं भावनाङ्गत्वम् इति वाच्यम्। कर्तृपरिच्छेदद्वारा तदुपपत्तेः इदं व्याख्यातम्। एकत्वं पुंस्त्वम् इत्यादीनां शङ्का क्रियते एकेन महोदयेन। कर्मणि षष्ठी विधानमस्ति खलु, तत्र श्रुतित्वव्यवहारः अस्ति वा इति समीचीनं पृष्टम्। अस्ति, अस्त्येव। यतोहि कर्मणि खलु षष्ठी विधीयते, कर्मत्वं च कारकम् इति कृत्वा कर्मणि षष्ठी स्थले श्रुतित्वव्यवहारः इष्यते। समीचीनम्। कर्तृपरिच्छेदद्वारा तदुपपत्तेः इति। अमूर्तायास्तस्याः कथं भावनाङ्गत्वं। पश्यतु, भावनां प्रति अङ्गत्वम् इत्युक्तम्। इदं मुख्यम् अङ्गत्वं न। एकत्वपुंस्त्वयोः भावनाद्वारा न भावनाङ्गत्वम्। एकत्वं कर्तृपरिच्छेदद्वारा भावनायाः अङ्गम् इत्युच्यते। यजेत इत्यत्र एकवचनं श्रुतम्। कस्य इदम् एकत्वं। यः यागं करोति सः एकः इति बोधयति। तस्मात् कर्तृनिष्ठमेव एकत्वं कर्तृद्वारा भावनायाम् अन्वेति। तस्मात् भावनाङ्गम् इत्युच्यते। भावनां प्रति एकत्वम् अङ्गम् इत्युच्यते। इदं च अङ्गत्वं किं रूपं। भाक्तम् अङ्गत्वं, न तु मुख्यम् अङ्गत्वम्। इदानीम् एका शङ्का। कर्तृपरिच्छेदद्वारा इत्युक्तम्। कर्ता कुत्र उपस्थितः इति शङ्का भवति। यतोहि भवन्मते आख्यातस्य कर्ता अर्थो नास्ति किल। भवन्मते भावना खलु आख्यातार्थः। भावना नाम कृतिः। तर्हि आख्यातप्रत्ययेन कर्ता नैव उपस्थितः। तर्हि अनुपस्थितकर्तृद्वारा कथम् अन्वयः इति शङ्का। अरुणया पिङ्गाक्ष्या एकहायन्या सोमं क्रीणाति इत्यत्र आरुण्यस्य द्रव्यपरिच्छेदद्वारा क्रयाङ्गत्वम् इति पूर्वमुक्तम्। तद् युज्यते। कुतः। तत्र द्रव्यम् उपस्थितम्। द्रव्यवाचकं पदम् अस्ति। गवा इति पदेन द्रव्यम् उपस्थितम्, अथवा एकहायनी इति पदेन द्रव्यम् उपस्थितम् इति वक्तुं शक्यते। एकहायनी इति पदं गोपरम्, गवा इति पदमपि गोपरमेव। तस्मात् द्रव्यस्य उपस्थापकः शब्दः तत्र वर्तते। तस्मात् द्रव्यपरिच्छेदद्वारा आरुण्यस्य अन्वयः इति तु समीचीनं। परन्तु अत्र कथम्
यजेत इत्यत्र आख्यातेन उक्ता या एकत्व संख्या सा कर्तृपरिच्छेद द्वारा भावनायाम् अन्वेति इति भवता वक्तव्यं चेत् कर्ता कथम् उपस्थितः इति वक्तव्यम्। तस्याः शङ्कायाः समाधानम् उच्यते कर्ता च आक्षेपलभ्यः इति। किमुक्तं? कर्ता आक्षेपलभ्यः। आक्षेपो नाम अर्थापत्ति प्रमाणम्। आक्षेपो नाम अर्थापत्ति प्रमाणम्। अर्थाद् अर्थाद् इत्युच्यते खलु, तत्र सर्वत्रापि अर्थापत्ति प्रमाणमेव। वैयाकरणैः व्यर्थं सत् ज्ञाप्यते इति उच्यते खलु, तदेव अर्थापत्ति प्रमाणम्। यदि एतादृशं तात्पर्यं तस्य न कल्प्येत तर्हि अस्मिन् सूत्रे एतत् पदग्रहणं व्यर्थं स्यात्। तस्मात् एतादृशः अर्थः अस्य वक्तव्यः अथवा एतादृशी परिभाषा ज्ञाप्यते इति वक्तव्यम्। एवं रीत्या निरूपयन्ति किल। इदम् अर्थापत्ति प्रमाणम्। तथा च यद् विना यद् अनुपपन्नं तत् तेन कल्प्यते इति एकः प्रमाणव्यापारः अस्ति। प्रकृते आख्यातेन भावना उच्यते। आख्यातस्य वाच्यार्थो भवति भावना। तथा च आख्यातं श्रुत्वा भावनायाः उपस्थितिर्भवति। भावना नाम कृतिः अथवा प्रयत्नः। प्रयत्नश्च प्रयत्नवन्तं पुरुषं विना अनुपपन्नः इति कृत्वा प्रयत्नवान् कश्चन पुरुषः आक्षिप्यते इत्युक्ते तत्र बोध्यते। आक्षिप्यते नाम निन्द्यते इत्यर्थो न। लोके आक्षेपो नाम निन्दा इत्यर्थे प्रयुज्यते। मया तस्य आक्षेपः कृतः, तेन मम आक्षेपः कृतः। लोकेन ग्रन्थेषु अपि प्रयुज्यते खलु। तदुपरि अयम् आक्षेपो वर्तते। निराकरणं खण्डनम् इत्यर्थे आक्षेपशब्दः। अत्र तथा न, तत् सूच्यते इत्यर्थे आक्षेपशब्दः। एवञ्च कर्ता आक्षेपलभ्यः। अर्थापत्ति प्रमाणेन कर्ता उपस्थीयते। भावना एव वाच्यार्थः यद्यपि, परन्तु सा भावना कर्तारं विना अनुपपन्ना इति कृत्वा भावनां कर्तारम् आक्षिपति। तदेव उक्तं सा च कर्तारं विना अनुपपन्ना इति तम् आक्षिपति। सा च भावना भावनावन्तं कर्तारं। भावनावान् इत्युक्ते कर्तैव। भावना नाम प्रयत्नः खलु। प्रयत्नवान् कर्ता, कृतिमान् कर्ता। कर्ता नाम कः? कर्तृत्वं नाम कृतिमत्वं। तथा च कर्ता इति शब्दस्यैव कृतिमान् इत्यर्थः। तस्मात् कृतिमन्तं पुरुषं विना भावना न भवति, न तिष्ठति इति कृत्वा आश्रयं लक्षयति, आक्षिपति इत्युक्तम्। आक्षिपति इत्यस्य वस्तुगत्या लक्षणा अपेक्षते। लक्षणया बोधयति इति अर्थो वक्तव्यः। यतोहि कश्चन न्यायो वर्तते, न हि शाब्दम् अशाब्देन अन्वेति अथवा न हि अशाब्दं शाब्देन अन्वेति इति। शब्देन उपस्थिते अर्थे शब्द भिन्नेन केनचित् प्रमाणेन उपस्थितः अर्थः अन्वयं न प्राप्नोति इति न्यायः। यथा गामानय इति एकस्य सकाशे आज्ञा कृता अन्येन। इदं वाक्यं सः शृणोति, गामानय इति शृणोति। तस्य कः बोधो भवति? गवानयने माम् अयं प्रेरयति इति बोधो भवति। एतादृशबोधस्य उत्पत्तेः पूर्वं सः पुरतः घटं पश्यति। इदानीं गां घटं च आनय इति तस्य बोधो भवति वा? न भवति किल। गामानय इत्युक्ते गामानय इत्येव बोधो भवति, ततु गां घटं च आनय इति। किमर्थं मया उक्तम् इति चेत् शब्देन उपस्थितः यः अर्थः तेन सह शब्द भिन्न प्रमाणेन उपस्थितः अर्थोपि यदि अन्वीयात् तर्हि प्रत्यक्ष इन्द्रियेण उपस्थितः घटः, इन्द्रियेण तत्र कश्चन घटो दृष्टः चक्षुषा, तस्यापि तत्र वाक्यार्थे अन्वयः स्यात्। तथा तु न दृश्यते, नानुभूयते अस्माभिः। तस्मात् किं वक्तव्यं? न हि
शाब्दम अशाब्देन अन्वयति अशाब्देन शब्द भिन्न प्रमाणेन उपस्थितेन अर्थेन सह शाब्दः अर्थः अन्वयं न प्राप्नोति इति वर्तते। इदं किमर्थं मया उक्तम् इति चेत् प्रकृते कर्ता आक्षेपलभ्यः इत्युक्तं किल। आक्षेपो नाम अर्थापत्ति प्रमाणम्। तर्हि अर्थापत्ति प्रमाणेन उपस्थितः यः कर्ता सः प्रकृतवाक्यार्थे अन्वयं कथं प्राप्नुयात् इति न प्राप्नुयादेव। अतः किं कर्तव्यं, लक्षणावृत्तिः आश्रयणीया। एवञ्च मीमांसकमते आख्यातस्य भावनायां शक्तिः भावनाश्रये कर्तरि लक्षणा। एका शंका क्रियते, शक्य संबंधो लक्षणा इति पक्षे कथम् इति। शक्य संबंधो लक्षणा इति पक्षमादायैव इदं वक्तुं शक्यते। शक्य संबंधो लक्षणा, इदानीम् आख्यातस्य शक्यार्थो भवति भावना। सा च भावना कर्त्रा सह संबद्धा वर्तते। भावनायाः कर्तरि संबंधो विद्यते। आश्रय आश्रयी भावः इति स्वीकुर्मः। नैयायिकरीत्या चेत् समवाय संबन्धः, मीमांसकरीत्या चेत् तादात्म्य संबन्धः। एवञ्च शक्य संबन्धस्तु तत्र अस्ति एव। यत्र तु बाधो भवति, शक्यार्थो बाधितः, तत्रैव लक्षणा इति तु शंका न कर्तव्या। शक्यार्थः बाधितश्चेदेव, शक्यार्थस्य अन्वयो बाधितश्चेदेव लक्षणा इति नास्ति। यतोहि अन्वयानुपपत्तिः लक्षणायाः बीजम् इति नियमो नास्ति, किन्तु तात्पर्यानुपपत्तिः लक्षणा बीजम् इत्युच्यते। तर्हि कर्तृनिष्ठा भावना बुध्यताम् इति तात्पर्यं तत्र अवगम्यते। तादृश तात्पर्यान्यथानुपपत्त्या इयं लक्षणा स्वीक्रियते इति वदामः। अतएव सर्वत्र लक्षणास्थले पूर्वम् अर्थापत्ति प्रमाणस्य प्रवृत्तिरस्ति इति सर्वैः अवगन्तव्यम्। कथम् इति चेत्, गंगायां घोषः इत्यत्र गंगापदस्य तीरे लक्षणा स्वीक्रियते खलु। तीरे लक्षणा स्वीक्रियते इति यदा लक्षणा स्वीक्रियते ततः पूर्वं लक्षणा बीजम् अपेक्षते। किं तद् लक्षणा बीजम् इत्युक्ते अन्वयानुपपत्तिर्वा तात्पर्यानुपपत्तिर्वा इति उच्यते। तत्र तात्पर्यानुपपत्तिः इत्येव, अन्वयानुपपत्तिः इति न। तात्पर्यानुपपत्तिरेव सर्वत्र अनुगता भवति। तात्पर्यानुपपत्तिः इत्यस्यापि कोऽर्थः, तात्पर्यानुपपत्तिरस्ति इति कृत्वा लक्षणा न आश्रीयते, किन्तु तात्पर्यानुपपत्ति ज्ञानम् अपेक्षते। तात्पर्यानुपपत्ति प्रतिसन्धानम् इति शब्दप्रयोगः क्रियते मुक्तावल्यादौ। तात्पर्यानुपपत्ति प्रतिसन्धानं नाम अर्थापत्ति प्रमाणस्यैव सह व्यापारः। कथम् इति चेत्, गंगापदस्य तीरार्थकत्वं यदि न स्यात् तर्हि तीरे घोषः इत्याकारक विवक्षा अनुपपन्ना स्यात्। वक्तुः विवक्षा भवति किल। गंगातीरवृत्ति घोषो बुध्यताम् इत्याकारक विवक्षा कदा उपपन्ना भवति, एतद्वाक्य घटकस्य गंगापदस्य तीरपरत्वं यदि न स्यात् तर्हि न उपपन्ना भवति इत्येवम् अर्थापत्ति प्रतिसन्धानं क्रियते। इदमेव तात्पर्यानुपपत्ति प्रतिसन्धानम् इत्युच्यते। इदमेव लक्षणायाः बीजम्। एतादृश तात्पर्यानुपपत्ति प्रतिसन्धाने सति ततः परं गंगापदात् लक्षणया इत्युक्ते शक्य संबंधेन तीरस्य उपस्थितिः इति क्रमः। एवमेव अत्रापि भावना यदा उपस्थिता भवति ततः परं यदि कर्ता नोपस्थितः स्यात् तर्हि कर्तृद्वारा कर्तृवृत्तिः इयं भावना अनुपपन्ना स्यात्। भावना भावनावन्तं विना अनुपपन्ना भवति इति कृत्वा अत्र अन्वयानुपपत्तिरप्यस्ति तात्पर्यानुपपत्तिरप्यस्ति। तस्मात् अवश्यं लक्षणा स्वीकर्तुं शक्यते। तथा च लक्षणया कर्तुः बोधः भवति। तथा च मीमांसकमते आख्यातस्य भावना वाच्यार्थः कर्ता लक्ष्यार्थः
एवञ्च वैयाकरणैः कर्तर्थकत्वम् आख्यातस्य यदुक्तं तन्न निवार्यते, तत्र शक्तिर्नास्ति इति उच्यते। तथा च लक्कर्मणि इति सूत्रेणापि न विरोधः। सूत्रं सर्वमपि सूत्रं शक्तिग्राहकम् इति वयं न मन्यामहे। क्वचित् लक्षणातात्पर्यग्राहकमपि सूत्रं भवति। इदं च सूत्रं लक्षणातात्पर्यग्राहकम् इति स्वीकुर्मः। अवश्यम् आख्यातेन कर्ता बोध्यते, न बोध्यते इति न, परन्तु न शक्त्या किन्तु लक्षणया बोध्यते इति न केवलं मीमांसकानां मतम् अपि तु नैयायिकानामपि इदमेव मतम् इति स्थितिः। इतः परम् अग्रे गमिष्यामि। सेयं श्रुतिः लिङ्गादिभ्यः प्रबला। लिङ्गादिभ्यः न लिङ्गादिभ्यः प्रबला अन्यथा पठितम्। तत्र इतः परं प्राबल्यदौर्बल्यभावः चिन्त्यते। वस्तुगत्या ग्रन्थस्य पठनात् पूर्वं वयम् एकवारं श्रुतिलिङ्गादिप्रमाणानां कथं विनियोजकत्वम् इति पुस्तकम् अनुद्घाट्य एकवारं पर्यालोचयामः। अन्यथा इदम् अग्रे निरूपयितुं कश्चन श्रमो भवति। यदा सामान्यतः उदाहरणानि उक्त्वा बुद्धौ संस्थाप्य अनन्तरं ग्रन्थं पठामः तदा सौकर्यं भवति इति मत्वा अहम् आदौ एकैकम् उदाहरणं श्रावयामि। सामान्यतः एतेषां लक्षणं च श्रावयामि। श्रुतिः कथं विनियोजिका इति तु एतावता उक्तम्। श्रुतिर्नाम विभक्तिश्रुतिरेव तत्र प्राधान्येन ग्राह्या भवति। तत्र अङ्गत्वं ज्ञायते अथवा अङ्गित्वं ज्ञायते। अङ्गत्वं वा अङ्गित्वं वा अन्यतरत् यदि ज्ञायते तर्हि अङ्गाङ्गिभावसम्बन्धो ज्ञायते इति कृत्वा श्रुत्या विनियोगो भवति इति तु समर्थितम्। इतः परं लिङ्गं नाम किम्? लिङ्गं नाम किम् इति वक्तव्यम्। सामर्थ्यं सर्वभावानां लिङ्गमित्यभिधीयते इति एकं वाक्यं। सामर्थ्यं सर्वभावानां लिङ्गमित्यभिधीयते इत्युच्यते। सामर्थ्यं सामर्थ्यम् इत्युक्ते सामर्थ्यं लोके यः अर्थः स एव शक्तिः। वस्तुगतं सामर्थ्यम् अथवा शब्दगतं सामर्थ्यम्, एतद्द्वयमपि लिङ्गम् इत्युच्यते। तत् सरलतया बोधयामि। मन्त्राः भवन्ति खलु, मन्त्राणां विनियोगो भवति लिङ्गेन। प्रायेण मन्त्राः लिङ्गेन विनियुज्यन्ते इत्युच्यते। तस्य अर्थः कः इति चेत् मन्त्रः यम् अर्थं प्रकाशयति तस्मिन् क्रियाविशेषे मन्त्रस्य विनियोगः इति सुलभतया निर्णेतुं शक्यते। मन्त्रः नाम एकं वेदवाक्यं। तेन मन्त्रवाक्यं श्रुत्वा यः अर्थः प्रतीयते तां क्रियां यदा अनुतिष्ठामः तदानीं सः मन्त्रः वक्तव्यः इति निश्चीयते। अयमेव लिङ्गेन मन्त्रविनियोगो नाम। यथा बर्हिर्देवसदनं दामि इत्येकः मन्त्रः। बर्हिर्देवसदनं दामि इति कश्चन मन्त्रः। बर्हिः इत्युक्ते तृणविशेषः, यज्ञे उपयुज्यते। देवसदनम् इत्यस्य पुरोडाशस्य स्थानम् इत्यर्थः। देवशब्देन तत्र पुरोडाशः उच्यते। देवसदनम् इत्युक्ते पुरोडाशः यस्मिन् स्थाप्यते तत् स्थानं देवसदनम् इति शब्देन उच्यते। अनन्तरं दामि इति वर्तते। दामि इत्यत्र दो अवखण्डने इति धातुः छिनद्मि इत्यर्थः। छेदनं करोमि इत्यर्थः। एवञ्च अनेन मन्त्रेण किं प्रतिपादितम् इति चेत् देवसदनं बर्हिः दामि। देवसदनम् इति बर्हिः इत्यस्य विशेषणम्। पुरोडाशः कुत्र स्थाप्यते इत्युक्ते बर्हिषाम् उपरि स्थाप्यते। तस्मात् बर्हींषि पुरोडाशस्य स्थापनस्थानं भवति। बर्हिषाम् उपरि एव पुरोडाशस्य स्थापनात्। तस्मात् बर्हिः कीदृशपदार्थः? देवसदनं भवति। अतः देवसदनं बर्हिः इति द्वितीयान्तं पदम्। देवसदनं बर्हिः दामि, बर्हिषः छेदनं करोमि इति मन्त्रस्य अर्थः। अयं मन्त्रः
कस्मिन् सन्दर्भे वक्तव्यः इति शंका भवति। तदानीं किं निश्चीयते? मन्त्रः यम् अर्थं प्रतिपादयति तस्य अर्थस्य अनुष्ठानकाले अयं मन्त्रो वक्तव्यः इति सुलभतया निश्चीयते। तथा च व्रीहीणां छेदनकाले, व्रीहीणां छेदनं कर्माङ्गं भवति, तत् छेदनकाले अयं मन्त्रः वक्तव्यः इति निश्चयः क्रियते। अयमेव लिङ्गेन विनियोगो नाम। इदं शब्दगतं लिङ्गम् इत्युच्यते। एवमेव अर्थगतं लिङ्गम् इत्यपि अपरं वर्तते। तत् किम् इत्युक्ते वस्तुसामर्थ्यं। वस्तूनां सामर्थ्यं दृष्ट्वापि अङ्गाङ्गिभावो निश्चीयते। इत्युक्ते लोके पदार्थाः भवन्ति खलु, लोके नाम यज्ञे विद्यमानाः ये पदार्थाः, यानि यानि उपकरणानि भवन्ति, तेषाम् उपकरणानां कुत्रचित् विनियोगः यदि श्रुत्या न कृतः, पश्यन्तु इदं सर्वं श्रुत्या यदि विनियुक्तं तर्हि लिङ्गस्य अपेक्षा नास्त्येव। श्रुतिर्नास्ति चेदेव लिङ्गम् अपेक्षते। पश्यतु इदानीं मन्त्राणां विषये मया उक्तं, मन्त्रः लिङ्गेन विनियुज्यते इत्युक्तं। यदा मन्त्रः ब्राह्मणवाक्येन साक्षात् श्रुत्या विनियुज्यते ततः परं लिङ्गं नापेक्षते। यथा पूर्वम् एकं दृष्टम् अस्माभिः, इमामग्रभणन् रशनामृतस्येत्यश्वाभिधानीमादत्ते, अयं मन्त्रविनियोगः। इमामग्रभणन् रशनामृतस्य इति मन्त्रः कुत्र पठनीयः इति अस्माकं शङ्कैव न जायते। कुतः शङ्का न जायते इति चेत् अश्वाभिधानीमादत्ते इति साक्षात् श्रुतिरेव बोधयति किल अस्मान्। तस्मात् तत्र श्रुत्या एव मन्त्रस्य विनियोगो जातः इति कृत्वा तत्र लिङ्गं न अस्माभिः चिन्त्यते, नैव मृग्यते, नैव अन्विष्यते। यद्यपि तत्र लिङ्गमस्ति तथापि तत्र श्रुत्या एव प्रथमतो विनियोगो भवति इति निश्चीयते। एका शङ्का तु क्रियते, यदा लिङ्गेनैव विनियोगो भवति तर्हि किमर्थं श्रुतिः तत्र अपेक्षते इति एका शङ्का भवति। यतोहि इमाम् अगृह्णन् रशनाम् इति अस्ति खलु मन्त्रे। रशनाम् अगृह्णन् इति मन्त्रे पदानि वर्तन्ते। अगृह्णन् इत्यस्य गृह्णन् इत्यर्थः। गृह्णन् इति तु छान्दसप्रयोगः। तर्हि रशनां गृह्णन् इति तु मन्त्रे अस्ति। तेन ज्ञायते रशनाग्रहणकाले अयं मन्त्रो वक्तव्यः इति। तर्हि किमर्थं श्रुतिः आगता? श्रुतेः किं प्रयोजनम्? इमाम् अगृह्णन् रशनामृतस्येत्यश्वाभिधानीम् आदत्ते इति किमर्थं वक्तव्यं? रशनाग्रहणे एव अयं मन्त्रः प्रयोक्तव्यः इति मन्त्रघटकानां पदानाम् अर्थं दृष्ट्वा एव अस्माभिः निश्चेतुं शक्यते किल इति एकः प्रश्नः कर्तव्यः। तदानीम् एवं समाधानं निश्चीयते। समाधानं नाम वाक्यस्य एवं तात्पर्यं निश्चीयते। इदं वाक्यं परिसंख्यां कर्तुम् इत्युक्ते रशनाग्रहणकाले अयं मन्त्रो वक्तव्यः इति तु मन्त्रस्य अर्थं दृष्ट्वा एव वयं ज्ञातुं शक्नुमः। यद्यपि तथापि अश्वाभिधानीम् आदत्ते इति विशिष्य विधानं कृतं किल श्रुत्या। तत् किमर्थम् इति चेत् तत्र प्रसंगे रशनाद्वयं वर्तते। एका तु गर्दभरशना, एका अपरा च अश्वरशना। तर्हि गर्दभरशना अपि अस्ति, अश्वरशना अपि अस्ति। तर्हि मन्त्रस्य अर्थं यः पश्यति सः इत्थं चिन्तयेत्, अयं मन्त्रः अश्वरशनायाः ग्रहणकाले अपि वक्तव्यः, गर्दभरशनायाः ग्रहणकाले अपि वक्तव्यः। तदानीं विधिः बोधयति अयं मन्त्रः अश्वरशनाग्रहणकाले वक्तव्यः इति बोधयति विधिः। इमामग्रभणन् रशनामृतस्येति अश्वाभिधानीम् आदत्ते इति विधिर्बोधयति। अयं विधिः किं बोधयति इत्युक्ते अश्वरशनाग्रहणकाले मन्त्रो वक्तव्यः इति कथयन् विधिः किम् अस्मान् ज्ञापयति? गर्दभरशनाग्रहणकाले मन्त्रो न वक्तव्यः इति ज्ञापयति। तस्मात् गर्दभरशना ग्रहणीया, ग्राह्या भवति, परन्तु तूष्णीं ग्राह्या। मन्त्रम् अनुक्त्वा एव तस्य ग्रहणं कर्तव्यम् इति विधेः तात्पर्यं निश्चीयते। अयमेव परिसंख्या विधिः इति अग्रे वक्ष्यते। परिसंख्या विधिवत् प्रतिभाति, परन्तु इतरनिवृत्तौ तात्पर्यं भवति।
अश्वरशनाग्रहणकाले मन्त्रो न वक्तव्यः इत्यत्रैव तात्पर्यम्। गर्दभरशनाग्रहणकाले मन्त्रो वक्तव्यः इति तु मन्त्रलिङ्गं दृष्ट्वा एव ज्ञायते। तर्हि विधि किं वदति इत्युक्ते गर्दभरशनाग्रहणकाले मन्त्रो न वक्तव्यः इति विधेस्तात्पर्यम् इति परिसंख्याविधिः इत्युच्यते। इदं पश्चात् पुनः निरूप्यते एव। एवञ्च लिङ्गेनैव मन्त्रस्य विनियोगः सामान्यतो भवति। कुत्रचित् विशिष्य श्रुतिः मन्त्रस्य विनियोगं करोति, तत्र एतादृशं प्रयोजनमस्ति इत्यवगन्तव्यम्। क्वचित् नियमार्थं क्वचित् परिसंख्यार्थम् इति व्यवस्था मीमांसकैः कृता भवति। अनन्तरम् अर्थनिष्ठं लिङ्गम् इत्यस्य उदाहरणं वक्तव्यम्। मया शब्दनिष्ठम् अर्थनिष्ठं चेति द्विविधं लिङ्गं वर्तते इत्युक्तं। तत्र शब्दनिष्ठं लिङ्गं मन्त्रस्य विनियोगे एव उपयुज्यते। अर्थनिष्ठं लिङ्गं तु अन्येषामपि बहूनां विनियोगाय उपयुज्यते। तत्र एकम् उदाहरणम् उच्यते। स्रुवेण आवद्यति, हस्तेन आवद्यति, स्वधितिना अवद्यति इत्यस्ति। स्रुवेण अवद्यति, स्रुवः इति कश्चन वर्तते, दण्डायमानः कश्चन दर्वीसदृशः उपकरणविशेषः। तेनैव आज्यादिकं गृहीत्वा होमः क्रियते। तत्र स्रुवेण अवद्यति, हस्तेन अवद्यति इति वाक्यद्वयं स्मरन्तु। अवदानरूपक्रिया कर्तव्या इति ज्ञायते। स्रुवेण इति तृतीया अस्ति, हस्तेन इत्यपि तृतीया अस्ति। तर्हि अवदानक्रियां प्रति स्रुवः करणं, हस्तः करणम् इति ज्ञायते। शङ्का कुत्र भवति इत्युक्ते कस्य अवदाने स्रुवस्य उपयोगः, कस्य अवदाने हस्तस्य उपयोगः इति शङ्का भवति। तदानीं कथं निश्चीयते? तत्र किमपि प्रमाणं नास्ति, श्रुतिर्नोपलभ्यते। श्रुतिस्तु विशिष्य न वदति अस्य अवदानं स्रुवेण कर्तव्यम्, अस्य अवदानं हस्तेन कर्तव्यम् इति तु विशिष्य श्रुतिर्न वदति। तर्हि अस्माभिः कथं निश्चयः कर्तव्यः? वस्तुसामर्थ्यं दृष्ट्वा निश्चयः कर्तव्यः। इत्युक्ते यस्य द्रव्यस्य अवदानकरणे स्रुवस्य सामर्थ्यं भवति, तस्य द्रव्यस्य अवदानं स्रुवेण कर्तव्यम्। एवमेव यस्य द्रव्यस्य अवदानकरणे हस्तस्य सामर्थ्यमस्ति, तस्य द्रव्यस्य अवदानं हस्तेन कर्तव्यम् इति वस्तुसामर्थ्यं दृष्ट्वा निर्णयं कुर्मः। तथा च आज्यावदाने स्रुवस्य करणत्वम्, ओदनादीनाम् अवदाने हस्तस्य करणत्वम् इत्येवं निश्चयः क्रियते। हस्तेन आज्यं न अवदीयते, किन्तु स्रुवेण अवदीयते। ओदनादिकं हस्तेन अवदीयते, न तु स्रुवेण अवदीयते। इत्येवं वस्तुसामर्थ्यं दृष्ट्वापि निर्णयः क्रियते। इदं सर्वम् अङ्गत्वप्रापणमेव। आज्यावदाने स्रुवस्याङ्गत्वम्, ओदनावदाने अथवा चरोः अवदाने हस्तस्याङ्गत्वम् इत्येवम् अंगांगिभावो निश्चीयते यदा श्रुतिर्न भवति तदानीम्। एवञ्च इदम् अर्थनिष्ठं लिङ्गम् इत्यस्य उदाहरणं भवति। एवञ्च लिङ्गप्रमाणेन कथं विनियोगो भवति इति मया सामान्यतः निरूपितम्। इतः परं वाक्यप्रमाणं वर्तते। वाक्यप्रमाणस्य किं लक्षणम् इति चेत् समभिव्याहारो वाक्यम् इति लक्षणं वक्ष्यते। समभिव्याहारो वाक्यम् इति लक्षणं वक्ष्यते। समभिव्याहारः इत्यस्य सहोच्चारणम् इत्यर्थः। किमपि पृष्टमस्ति, यद्यदहं वदामि तत्सर्वं पुस्तके अग्रे भविष्यति इति। अवश्यं भविष्यति, तथापि अहं किमर्थं वदामि इत्युक्ते प्रथमतः इदं मनसि संस्थाप्य अनन्तरमेव अग्रे अस्माभिः विशेषविचारः कर्तुं शक्यते। अतः सामान्यतः मनसि एका कल्पना भवतु इत्येतदर्थम् अहं वदन्नस्मि। समभिव्याहारो वाक्यम्, शेषशेषिवाचकपदानां सहोच्चारणम्। तत्र एकम् उदाहरणम् उच्यते। धेनुर्दक्षिणा इति वाक्यम्। इदं वाक्यं श्रुत्वा दक्षिणां प्रति धेनुः अङ्गम् इति प्रतीतिर्जायते खलु सर्वेषां? जायते। धेनुर्दक्षिणा, दक्षिणा इति एका क्रिया।
दक्षिणा इत्येका क्रिया ऋत्विगानति साधनं दक्षिणा इति दक्षिणायाः लक्षणम् ऋत्विगानति साधनं दक्षिणा ऋत्विजाम् आनतिः यथा भवेत् तदर्थं यत् साधनं भवति सा दक्षिणा इत्युच्यते दक्षिणायाः दृष्टं प्रयोजनं स्वीकृत्य अत्र लक्षणं कृतं तावदेव अदृष्टार्थापि भवति दक्षिणा ऋत्विजाम् आनतिः आनतिर्नाम ते ऋत्विजः कार्यक्रमस्य समाप्तिपर्यन्तं स्वोचितं कर्माणि कुर्वाणाः तत्र तिष्ठेयुः किल अन्यथा स्वेच्छया यत्किमपि कुर्वन्ति चेत् तत्र क्लेशो भवति तस्मात् ऋत्विजां वशित्वम् अपेक्षते वशवर्तित्वम् अपेक्षते इदमेव वशवर्तित्वम् आनतिः इति शब्देन उच्यते कदा वशवर्तित्वं भवति इत्युक्ते तेषां कृते यत्किञ्चित् लभ्यते चेत् वशवर्तित्वं भवति इति तु लोके प्रत्यक्षं तदादाय इदं लक्षणं कृतमस्ति दक्षिणायाः प्रत्यक्षं प्रयोजनं तदेव दक्षिणा धनमेव खलु तर्हि धनं नाम अस्माकं भाषया इदानीं धनम् इति यद् उच्यते तदेव धनम् इति न तदपि भवति अन्यदपि भवति सुवर्णमपि भवति रजतमपि भवति धेनुरपि भवति वस्त्रमपि भवति सर्वं धनमेव एवं रीत्या धेनुर्दक्षिणा इत्युच्यते दक्षिणायाः धेनुः अङ्गम् इति ज्ञातव्यम् अस्माद् वाक्यात् अत्र श्रुतिर्नास्ति दक्षिणया धेन्वा दक्षिणां भावयेत् इति अर्थः अपेक्षते परन्तु धेन्वा इति तृतीया नास्ति किल दक्षिणाम् इति द्वितीयापि नास्ति तस्मात् अत्र श्रुत्या विनियोगः इति वक्तुं न शक्यते अतः किं कर्तव्यं वाक्येन विनियोगः इत्युच्यते किं नाम वाक्यम् इति चेत् अङ्गाङ्गिवाचकपदयोः सहोच्चारणम् इति अङ्गत्वेन भवितुं यद् योग्यम् अंगित्वेन च भवितुं यद् योग्यं तद्वाचकयोः तद्वाचकयोः शब्दयोः एकस्मिन् वाक्ये प्रवेशः अस्ति चेत् तद्वाक्यं वाक्यप्रमाणम् इत्युच्यते वाक्यप्रमाणं वाक्यम् इत्युक्ते सामान्यतः वाक्यलक्षणम् इति न वाक्यं वाक्यमिति लोके उच्यते खलु तस्य अत्र लक्षणम् उच्यते इति न मन्तव्यम् इदं विनियोजकं वाक्यप्रमाणं वाक्यम् इति पृथगेव एकमस्ति वाक्यम् इति उच्यते लोके अस्माभिः वाक्यम् इति उच्यते खलु तस्य पृथगेव लक्षणं मीमांसकैः कृतम् अर्थैकत्वादेकं वाक्यं साकाङ्क्षं चेत् विभागे स्यात् इति जैमिनीयं सूत्रम् अनेन सूत्रेण वाक्यस्य लक्षणम् उक्तं सामान्यतः वाक्यस्य विनियोजकप्रमाणभूतस्य वाक्यस्य न लोके आकाङ्क्षादिमत्पदसमूहो वाक्यम् इति वाक्यप्रमाणम् इत्युच्यते खलु आप्तवाक्यम् इत्यादि स्थले वाक्यं वाक्यम् इति उच्यते तस्य लक्षणम् अत्र नोच्यते इदं तु विनियोजकं वाक्यप्रमाणम् इति पृथगेव सामान्यतः लोके वाक्यप्रमाणम् इति यदुच्यते तस्य लक्षणं जैमिनिना अन्यत्र उक्तमस्ति तदेव मया पूर्वमुक्तं किमुक्तं साकाङ्क्षं चेत् अर्थैकत्वाद् एकं वाक्यं साकाङ्क्षं चेत् विभागे स्यात् इति एकं वाक्यमुक्तम् तत्र विषये अनेके विचाराः वर्तन्ते भिन्नप्रतीति विशेष्य अनेक मुख्य विशेष्यराहित्ये सति अन्वीयमानयोः पदयोः अनन्वये अनिवृत्ताकाङ्क्षत्वम् इत्यादि परिष्कारादिकं कुर्वन्ति तत्र खण्डदेवाचार्याः तत्र वाक्यार्थादि विचारः कर्तुं शक्यते तत् तादृशनिरूपणं तत्र अस्ति तत् भिन्नम् इदं तु अन्यदेव तदपि लक्षणं जैमिनिना किमर्थम् उक्तम् इति चेत् केवलं वाक्यप्रमाणस्य किं लक्षणम् इति आकाङ्क्षा न भवति जैमिनिना वाक्यप्रमाणस्य लक्षणम् एतदर्थम् उक्तम् एकं वाक्यम् इति कियत्पर्यन्तं कस्मादारभ्य कियत्पर्यन्तम् एकं वाक्यम् इति वक्तव्यं भवति तदर्थं वाक्यप्रमाणस्य लक्षणम् तस्यापि कश्चन उपयोगः अत्र भवति तत्पश्चात् वक्ष्यते अनन्तरं वदिष्यामि एवञ्च सामान्यतः वाक्यप्रमाणम् इति यदुच्यते तत् किं शेषशेषिवाचकपदयोः सहोच्चारणम् इति धेनुर्दक्षिणा इति उदाहरणं मया उक्तं तत्र धेनुः शेषः शेषो नाम अङ्गं शेषी नाम अङ्गी शेषी अत्र कः दक्षिणा दक्षिणां प्रति धेनुः अङ्गं
तर्हि शेषशेषिवाचकपदयो दक्षिणापदं धेनुपदं च तयोः पदयोः सहोच्चारणं सहोच्चारणं नाम समभिव्याहारः एकस्मिन् वाक्ये प्रवेशः अस्ति किल धेनुर्दक्षिणा इति किल वाक्यं तस्मात् अत्र धेनोः दक्षिणाङ्गत्वं वाक्यप्रमाणेन ज्ञायते इत्युच्यते अत्र श्रुतिर्नास्ति श्रुतिरस्ति इति कदा वक्तुं शक्यते द्वितीया वा तृतीया वा तत्र श्रूयेत तदानीमेव श्रुतिरस्ति इति वक्तुं शक्यते तदत्र नास्ति इतः परं प्रकरणप्रमाणम् इत्युच्यते प्रकरणप्रमाणं नाम उभयाकाङ्क्षा प्रकरणम् इति तस्य लक्षणम् उच्यते उभयाकाङ्क्षा इत्युक्ते उभयी आकाङ्क्षा उभयाकाङ्क्षा उभयोः आकाङ्क्षा भवति इत्युक्ते एकस्मिन् प्रकरणे क्रियाद्वयं भवति तयोः क्रिययोः आकाङ्क्षा भवति एकस्याः क्रियायाः उपकारकविषयक आकाङ्क्षा अन्यस्याः क्रियायाः उपकार्यविषयक आकाङ्क्षा तया आकाङ्क्षया तयोः परस्परान्वयो भवति तथा च अङ्गाङ्गिभावो ज्ञायते इति निरूपयामः अयं नष्टाश्वदग्धरथन्यायः इत्युच्यते लौकिकन्यायः अयमेव नष्टाश्वदग्धरथन्यायः कस्यचित् अश्वः नष्टः अपरस्य रथो नष्टः तर्हि इदानीम् उभाभ्यामपि दूरं गन्तव्यं यस्य सकाशे रथो वर्तते तस्य सकाशे अश्वो नास्ति यस्य सकाशे अश्वः वर्तते तस्य सकाशे रथो नास्ति तर्हि रथवान् पुरुषः अश्वस्य आकाङ्क्षां करोति अश्ववान् पुरुषः रथस्य आकाङ्क्षां करोति तदानीं तौ सौहृदं प्राप्य परस्परं स्वहस्ते विद्यमानं परस्परं प्रदाय रथे अश्वं बद्ध्वा देशान्तरं प्राप्नोति इति यथा लोके भवति तद्वत् उभयाकाङ्क्षा उभयोः आकाङ्क्षा भवति खलु भृत्यस्य सेवकः अपेक्षते इति आकाङ्क्षा सेवकस्य तु जीवनार्थं धनम् अपेक्षते इति आकाङ्क्षा तर्हि किं भवति भृत्यस्य प्रभोः भृत्यस्य न प्रभोः सेवकः भृत्यः अपेक्षते इति आकाङ्क्षा भृत्यस्य तु धनम् अपेक्षते इति आकाङ्क्षा तदानीं पयोः परस्परं सम्बन्धो भवति भृत्यः प्रभोः सेवां करोति धनम् आर्जयति सोऽपि जीवति प्रभुरपि जीवति तद्वत् एकस्मिन् प्रकरणे एकं प्रधानं भवति प्रधानस्य फलवत्वं ज्ञातं प्रधानस्य आकाङ्क्षा का इत्युक्ते मम उपकारकाः के इत्याकाङ्क्षा तदानीं तस्मिन् प्रकरणे अनेकाः क्रियाः निर्दिष्टाः वर्तन्ते तासां क्रियाणां फलं नास्ति तदानीं ताः क्रियाः आकाङ्क्षां कुर्वन्ति वयं किमर्थम् अत्र स्मः इति तदानीम् अनयोः परस्परम् उपकार्योपकारकभावो ज्ञायते तदानीं परस्परं सम्बन्धो भवति अयमेव प्रकरणेन विनियोगः इत्युच्यते यथा दर्शपूर्णमासप्रकरणे प्रयाजाः पठिताः वर्तन्ते प्रयाजानां किं भावयेत् इत्याकाङ्क्षा भवति इत्युक्ते मया कस्य उपकारः कर्तव्यः इत्याकाङ्क्षा भवति दर्शपूर्णमासयोः उपकारकाकाङ्क्षा भवति तदानीं तयोः परस्परान्वयो भवति अङ्गत्वं ज्ञायते प्रयाजाः दर्शपूर्णमासाङ्गम् इति निश्चीयते अयं प्रकरणेन विनियोगः प्रकरणं नाम अधिकाराख्यं प्रकरणम् इत्यपि अर्थो वर्तते उभयाकाङ्क्षारूपं प्रकरणम् इत्यपि अर्थो वर्तते अधिकाराख्यं प्रकरणं नाम कांटेक्स्ट इत्यर्थः तस्मिन्नपि अर्थे प्रकरणशब्दस्य प्रयोगः अस्ति अस्मिन्नपि अर्थे प्रकरणशब्दस्य प्रयोगः अस्ति इति अवगन्तव्यम् इतः परं स्थानेन विनियोगः इत्युच्यते स्थानं नाम उपस्थितिः यस्मिन् सन्दर्भे यस्य उपस्थितिर्जायते तत् तस्य अङ्गम् इति निश्चीयते इदं सर्वं कथम् आलोचनीयम् इत्युक्ते पूर्वं प्रमाणं प्रबलं भवति किल तस्मात् श्रुतिरस्ति चेत् श्रुत्या एव विनियोगः श्रुतिर्नास्ति वा तर्हि लिङ्गमस्ति वा इति परीक्षा क्रियते तर्हि लिङ्गमस्ति चेत् लिङ्गेन विनियोगः यदि लिङ्गमपि नास्ति तर्हि वाक्येन विनियोगः यदि वाक्यमपि नास्ति तर्हि प्रकरणेन विनियोगः यदि प्रकरणमपि नास्ति तर्हि स्थानेन विनियोगः एवं रीत्या ज्ञातव्यम् अग्रे समाख्या इति अन्तिमं प्रमाणमपि वर्तते समाख्या नाम यौगिकशब्दः इति उच्यते आध्वर्यवम् इत्यादि शब्दाः वर्तन्ते तैः शब्दैः अध्वर्यादीनां कर्तृत्वेन विनियोगः
इत्यादिकम् उच्यते। इदं सामान्यतः मया इदानीं युष्माकं कृते निवेदितम्। उत्तरोत्तरं बलीयः इति न शंका प्रदर्शिता। उत्तरोत्तरं बलीयः इत्यर्थो वा इति पृष्टं। तथा न, पूर्वं पूर्वं बलीयः इति। पूर्वं पूर्वं बलीयः। श्रुतिः सर्वप्रबला, लिङ्गं तदपेक्षया दुर्बलं, वाक्यं तदपेक्षयापि दुर्बलम्। एवं रीत्या उत्तरोत्तरं दुर्बलम् इति अयं न्यायः भवति। तत्र अयं न्यायः इत्युक्ते कथम् एवं दौर्बल्यं जातम् इत्यपि मया पूर्वमेव एकवारम् उक्तमासीत्। लिङ्गं साक्षात् विनियोगं न करोति, किन्तु श्रुतिं कल्पयित्वा एव विनियोगं करोति। वाक्यम् अपि लिङ्गं श्रुतिं च कल्पयित्वा विनियोगं करोति। प्रकरणं वाक्यं लिङ्गं श्रुतिं च कल्पयित्वा विनियोगं करोति। एवञ्च पूर्वं पूर्वं प्रमाणं प्रकल्प्य उत्तरम् उत्तरं प्रमाणं विनियोगं करोति इति कृत्वा विनियोगः पश्चात् भवति। एवं सत्यं परनित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः इति वैयाकरणानां परिभाषा वर्तते। तद् वैयाकरणानां न्यायः। अयं च एतादृशन्यायः वस्तुगत्या कथम् अवगन्तव्यः? वैयाकरणानाम् अनेके न्यायाः लौकिकन्यायास्तु न। केचन न्यायाः लौकिकन्यायाः भवन्ति, अनेके वैयाकरणन्यायाः लौकिकन्यायाः न, किन्तु पाणिनीयपरिभाषारूपाः भवन्ति। यथा पूर्वत्रासिद्धम् इत्युच्यते। पूर्वत्रासिद्धम् इति कश्चन लौकिकन्यायो न, पूर्वं विद्यमानम् असिद्धं भवति इति कश्चन लौकिकन्यायो नास्ति। तर्हि कथं तद् अवगन्तव्यम् इत्युक्ते पाणिनीये शास्त्रे तादृशी काचन व्यवस्था भगवता पाणिनिना कृता इति स्वयमेव सः बोधयति, तावदेव। तत् तस्मिन् पाणिनीयसूत्रेष्वेव, तेषु पाणिनीयसूत्रेष्वेव तस्य किं भवति, अप्लिकेशन् कर्तव्यम्, अन्यत्र तु तस्य योजनं न कर्तव्यम्। सः कश्चन लौकिकन्यायः इति नास्ति। एवमेव परनित्यान्तरङ्गापवादानाम् इत्यत्रापि तत्र व्याकरणसम्प्रदायज्ञानाम् अयं भाष्यादिकाराणां मुखादिदं ज्ञायते इत्युक्ते पाणिनीयसूत्रेषु एतादृशी काचन व्यवस्था वर्तते इति। तत्र लोके तथा किञ्चित् दृश्यते इत्यादिकं नापेक्षते। तत्र परं परस्य प्राबल्यं तदपेक्षया नित्यसूत्रस्य प्राबल्यम्, एवं रीत्या तत्र कश्चन क्रमः तैः कल्प्यते। तस्य क्रमस्य शास्त्रज्ञापितः न्यायः तत्र बलीयान्। एते न्यायाः तस्मिन्नेव तेनैव शास्त्रेण ज्ञापिताः। वैयाकरणास्तथैव परिभाषां निरूपयन्ति। सूत्रेण ज्ञापिता परिभाषा, लोकसिद्धा परिभाषा। लोकसिद्धा परिभाषा चेत् सः कश्चन लौकिकन्यायो भवति। यदा ज्ञापकसिद्धा परिभाषा उच्यते तर्हि सूत्रकारेण ज्ञापितत्वादेव सा परिभाषा, सः न्यायः शास्त्रे अस्ति इति अवधार्यते। लोके सः कश्चन न्यायो भवति इति न। एवमेव मीमांसाशास्त्रेपि, मीमांसाशास्त्रे अयं विशेषः। प्रायेण अनेके न्यायाः लोकसिद्धा एव निरूप्यन्ते। लोकसिद्धा एव, प्रायेण न्यायाः लोकसिद्धाः। तेषां न्यायानां लोकव्यवहारे सुलभः उपयोगो वर्तते। मीमांसकानां कः विशेषः इत्युक्ते लोकव्यवहारस्य कृते इदानीं किमपि न कर्तव्यं। लोकव्यवहारे ते न्यायाः अयत्नसरलतया अस्माभिः प्रयुज्यन्ते एव। तेषां न्यायानां शास्त्रतात्पर्यनिर्णये कथम् उपयोगः कल्पयितुं शक्यते इति आनीयते। वाक्यतात्पर्यनिर्णये कथम् उपयोगो भवति इत्येतत् निरूपितम् इत्येतत् विवृतम्, एतत् स्पष्टीकृतम् इति इदमेव तत्र मीमांसाशास्त्रस्य विशेषः। यथा पश्यन्तु, प्रथमातिक्रमणे मानाभावः, अयं कश्चन न्यायः लोकसिद्धो न्यायः भवति खलु। यदा अस्माभिः किम् उच्यते, क्यू सिस्टम् यदा परिपाल्यते, प्रथमः यः तिष्ठति तस्य कृते प्रथमतः कार्यं भवति। टिकेट् कौण्टर् मध्ये क्यू रूपेण तिष्ठति। पुरतः यः वर्तते तस्य प्रथमतः कार्यं सिद्ध्यति। प्रथमातिक्रमणं यदि कश्चित् करोति तस्य उपरि ताडनं भविष्यति। अयं न्यायः लोके वर्तते, कोऽपि क्लेशो नास्ति। अयं न्यायः लोके अयत्नसरलतया अस्माभिः परिपाल्यते। असतिबाधके तु सर्वत्र योजनीयं। तत् सतिबाधके सर्वोऽपि न्यायः त्यज्यते। असतिबाधके इत्येव सर्वोऽपि न्यायः तथैव। न्यायस्वरूपे असतिबाधके इति नैव वक्तव्यं।
यतः असति बाधके इति तु किमुच्यते तद् अनुक्तसिद्धम् अण्डर्स्टुड् अस्ति अनुक्तसिद्धं सर्वोऽपि न्यायः एवमेव तस्मात् अयं न्यायः इदानीं प्रथमाधिक्रमणे मानाभावः इत्ययं न्यायः मीमांसकैः व्युत्पाद्यते मीमांसकैर्व्युत्पाद्यते इत्यस्य कोऽर्थः अयं न्यायः लोके सिद्ध एव न्यायः वाक्यार्थनिरूपणोपयोगितया तस्य तस्य उपयोगः प्रदर्श्यते इत्यर्थः न्यायस्य व्युत्पादनं नाम तदेव इदानीम् एते न्यायाः भवन्ति खलु मया इदानीं यदुक्तं तद् मया कथमिति उपपादनीयम् इदानीं श्रुतिलिङ्गवाक्यप्रकरणस्थानसमाख्यानां पारदौर्बल्ये समवाये पारदौर्बल्यम् अर्थविप्रकर्षात् इति जैमिनीयं सूत्रम् इदं सूत्रं वैयाकरणानामपि ग्रन्थेषु उदाह्रियते श्रुतिलिङ्गवाक्यप्रकरणस्थानसमाख्यानाम् एतेषां षण्णां प्रमाणानां समवाये पारदौर्बल्यम् अर्थविप्रकर्षात् इति समवाये इत्यस्य कोऽर्थः समवायसम्बन्धः इति न एकत्र प्रवेशे इत्यर्थः एकत्र न्यायद्वयं यदा प्रमाणद्वयं श्रुतिः वर्तते लिङ्गं च वर्तते श्रुतिः अन्यत् कथयति लिङ्गम् अन्यत् कथयति इत्युक्ते श्रुत्यनुसारेण अन्यो निर्णयः भवति लिङ्गानुसारेण अन्यो निर्णयः भवति एतादृशसन्दर्भे किं कर्तव्यं तत्रैव खलु प्राबल्यदौर्बल्यभावश्चिन्तनीयः यत्र तु श्रुतिर्यद् वदति लिङ्गमपि तदेव वदति वाक्यमपि तदेव वदति प्रकरणमपि तदेव वदति तर्हि क्लेशः एव नास्ति अयं प्रमाणसम्प्लवः इत्युच्यते शास्त्रेषु एकस्मिन् विषये यत्र अनेकानि प्रमाणानि भवन्ति तदा अस्माकं सौकर्यमेव प्राबल्यदौर्बल्यभावः एव नैव चिन्तनीयः प्रत्यक्षेण यद् दृश्यते तदेव अनुमानमपि बोधयति तदेव कश्चित् आगत्य उपदिशति इति मन्यताम् तर्हि तस्मिन् विषये प्रत्यक्षप्रमाणमपि अस्ति अनुमानमपि अस्ति शब्दप्रमाणमपि अस्ति समीचीनं तत् प्रमेयं तथैव इति अस्माकं दृढीभवति परन्तु यत्र एकं प्रमाणम् एकं निरूपयति अन्यप्रमाणदृष्ट्या अन्यत् लभ्यते तर्हि किं कर्तव्यं द्वयोर्मध्ये एकं प्रमाणम् अन्येन बाध्यते इति निश्चेतव्यं यतोहि विरुद्धं द्वयमपि समीचीनं न भवति विरुद्धयोर्मध्ये एकस्यैव प्रामाण्यम् अंगीकर्तव्यं कस्य प्रामाण्यम् इत्युक्ते यत् प्रबलेन प्रमाणेन बोधितं तस्यैव प्रामाण्यम् इति वक्तव्यं तर्हि प्रबलं प्रमाणं दुर्बलस्य प्रमाणस्य बाधकं भवति इति निश्चीयते तर्हि किं प्रबलं प्रमाणं किं दुर्बलं प्रमाणम् इति सर्वत्र आलोचनीयं भवति तदर्थम् अनेके सम्प्रदायाः शास्त्रेषु वर्तन्ते तत्र अयमेकः सम्प्रदायः तत्र श्रुतिलिङ्गादिप्रमाणानां मध्ये कस्य प्राबल्यम् इति कथं निश्चेतव्यम् इति आचार्यः वदति श्रुतिलिङ्गवाक्यप्रकरणस्थानसमाख्यानां समवाये इत्युक्ते एतेषु मध्ये द्वयोर्वा त्रयाणां वा प्रमाणानाम् एकत्र परस्पर विरुद्धार्थ बोधकानां प्रमाणानाम् एकत्र सन्निवेशे सति एकत्र विरुद्धार्थकतया एकत्र प्रवेशे सति किं कर्तव्यं पारदौर्बल्यं परस्य प्रमाणस्य दौर्बल्यं परस्य उत्तरस्य दौर्बल्यं श्रुत्यपेक्षया लिङ्गं दुर्बलं श्रुतिलिङ्गयोरपेक्षया वाक्यं दुर्बलं श्रुतिलिङ्गवाक्यानाम् अपेक्षया प्रकरणं दुर्बलम् एवं रीत्या निर्णेतव्यम् इति निश्चीयते एतत् सर्वं लोके भवति वा इत्युक्ते भवति इति अहं कथञ्चित् निरूपयामि किमपि उदाहरणं वक्तव्यम् एकं सन्दर्भम् अहं दर्शयामि एका इत्युक्ते श्रुतिस्थाने कस्यचित् पुरुषस्य आज्ञा एका सभा आरभ्यते इति मन्यताम् एका सभा आरभ्यते तस्याः सभायाः आरम्भे एकं मङ्गलपद्यं गेयं वर्तते मङ्गलपद्यस्य गानं कर्तव्यमस्ति कः तत्र गानं कुर्यात् इति निश्चयः कर्तव्यः यः गानं करोति मङ्गलपद्यस्य गानं यः करोति सः मंगलपद्यगानम् इत्येतां क्रियां प्रति कर्तृत्वेन अंगं भवति इति ज्ञातव्यम्
तत्र कश्चन अङ्गाङ्गिभावव्यवहारः अस्ति इति वक्तव्यं खलु। किम् अङ्गी किम् अङ्गम् इत्युक्ते क्रिया अङ्गी, क्रिया अङ्गिनी, अङ्गं नाम उद्देश्यं। क्रियाम् उद्दिश्य कश्चन पुरुषः निश्चीयते। मङ्गलपद्यगानक्रियां प्रति कश्चन पुरुषः तस्य कर्ता अङ्गत्वेन निश्चेतव्यः भवति। इत्युक्ते केन पुरुषेण मङ्गलपद्यं गेयम् इति निश्चयः कर्तव्यः। कथं निश्चेतव्यम् इति वयं कथम् आलोचयामः। यदि तस्य कार्यक्रमस्य निर्वाहकः कश्चन वर्तते, महान् पुरुषः कश्चन वर्तते, स एव तस्य सर्वात्मना निर्वाहकः, तस्य सकाशे पृष्ट्वा एव सर्वैरपि किमपि कर्तव्यम् इति मन्यतां, तर्हि स एव वदति अयमिदं कुर्यात् अयमिदं कुर्यात् इत्येवं वदति। तर्हि देवदत्तः मङ्गलपद्यं गायेत् इति सः यदि साक्षात् आगत्य वदति देवदत्तेन मङ्गलपद्यगानं कर्तव्यं सः उक्तवान् इति मन्यताम्। इतः परम् अस्माकं शङ्का एव न भवति। केन कर्तव्यं? तेन उक्तं खलु, निर्वाहकेण उक्तमस्ति, इतः परं शङ्का एव नास्ति। तर्हि श्रुत्या विनियोगो जातः। इतः परम् अन्येषां प्रमाणानां पर्यालोचनं नापेक्ष्यते। यदि तेन किमपि नोक्तम् इति मन्यतां तर्हि किं कुर्मः? अस्माभिरेव किञ्चित् कश्चन निर्णयः कर्तव्यः। तर्हि वयं निर्णयं कर्तुं कम् उपायं शरणीकुर्मः इत्युक्ते तत्र स्थितानां मध्ये कस्य योग्यता वर्तते इति परीक्षणीयं। यः गानं कर्तुं योग्यो भवति तस्य तत्र कर्तृत्वेन अङ्गत्वं प्रापणीयम् इति निर्णयं कुर्मः। तर्हि इदमेव लिङ्गेन विनियोगः इत्युच्यते। लिङ्गं श्रुतिं कल्पयित्वैव विनियोजकम् इत्युक्तं खलु, तस्यापि आशयः अत्र लभ्यते। कथम् इत्युक्ते तत्र उपरिष्टात् तस्य अङ्गीकारः प्राप्तव्यः। वयं तु तस्य निर्वाहकस्य अधस्तात् कार्यं कुर्मः। वयमेव एकस्य योग्यतां दृष्ट्वा अस्य योग्यता वर्तते, देवदत्तस्तु गाने समर्थो वर्तते, तस्मात् स एव मङ्गलपद्यस्य गानं कुर्यात् इति अस्माभिः निश्चेतुं न शक्यते। तत्र उपरि गत्वा तस्य हस्ताङ्कनं स्वीकर्तव्यं। यः निर्वाहकः मुख्यो वर्तते, मुख्याधिकारी यः वर्तते कार्यक्रमस्य, तस्य सकाशे गत्वा किं कर्तव्यं? तत्र अप्रूवल् सम्पादनीयं। तर्हि श्रुतिः कल्पनीया इत्यर्थः। मया कथञ्चित् लौकिकरीत्या बोधयितुं यत्नः क्रियते। तर्हि योग्यतावत्वमात्रेण तत्र निश्चयः कर्तुं न शक्यते। अतः प्रभुस्तादृशः। तत्र अस्माभिः तदधीनैः अधीने विद्यमानैः स्वयमेव निर्णयः कृतश्चेत् सः मुख्यनिर्वाहकः यः वर्तते सः कुप्यति। तादृशः कश्चन प्रभुः सः। तद्वदेव इदानीम् अत्र श्रुतिरस्ति। यतोहि चोदनालक्षणोऽर्थो धर्मः। चोदना किं मन्यते? मयैव धर्मो बोधनीयः इति चोदनायाः धार्ष्ट्यमस्ति। चोदना प्रभुतुल्या अस्ति। सा मन्यते मयैव धर्मो बोधनीयः, मत्सकाशादेव धर्मः अवगन्तव्यः। चोदना नाम विधिवाक्यं। स्वयमेव युष्माभिः किमपि न कल्पनीयं, मम सकाशे अनुज्ञां प्राप्यैव कर्तव्यम् इति श्रुतिः मन्यते। तस्मात् योग्यता दृश्यते इत्येतावन्मात्रेण अस्माभिः अङ्गाङ्गिभावो न निश्चेतव्यः, किन्तु श्रुतिं कल्पयित्वा इति अस्य सामान्यतः अयम् अभिप्रायः। तर्हि श्रुतिं योग्यतारूपं लिङ्गं श्रुतिं कल्पयित्वैव नियोजकं भवति। इदानीं मया उक्तसन्दर्भे तत्र पुनः आगच्छामः। यदि इदानीं पश्यन्तु, मङ्गलपद्यं केनचित् गेयमस्ति, तत् केन गेयम् इत्युक्तौ योग्यतां दृष्ट्वा निर्णयः कर्तुं शक्यते। परन्तु योग्यतां परीक्षितुम् इदानीम् अवकाशो नास्ति। कस्यापि योग्यता न ज्ञायते, कः तत्र योग्यः इति नैव एतावता निश्चितमस्ति। तर्हि किं कुर्मः? तस्यामपि अवस्थायां किमपि समभिव्याहारः कश्चन पूर्वमेव देवदत्तः गायति इति पूर्वमेव कुत्रचित् श्रुतमस्ति। देवदत्तः गायति इति कुत्रचित् श्रुतं, स च देवदत्तः अत्र अस्ति। तर्हि तस्य योग्यता अवश्यं स्यात् इति अस्माभिः आलोचयितुं शक्यते। सः अन्यत्र गायति इति अस्माभिः श्रुतमस्ति, सः अत्र अस्ति वा? अत्र अस्ति। तर्हि अत्रापि गानं सः कुर्यात्। अत्रापि गानकरणे तस्य योग्यता अस्माभिः कल्पयितुं शक्यते। यदि अन्यत्र गायति इति कुत्रचित् समभिव्याहारः श्रुतश्चेत् अत्रापि तस्य
गाने योग्यतां वयं कल्पयितुं शक्नुमः। अस्तु, तर्हि लिङ्गं कल्पितं। लिङ्गं कल्पयितुं किं कर्तव्यम्? उपरिष्टात् तस्य आर्डर् स्वीकर्तव्यं। तर्हि श्रुतिः कल्पनीया। एवञ्च वाक्यं लिङ्गं श्रुती च कल्पयित्वा विनियोजकं भवति इति तस्यैव अत्र कर्तृत्वेन अङ्गत्वम् इति निश्चयं कुर्मः इति एकम् उदाहरणम्। इदानीं तदपि नास्ति इति मन्यताम्। तस्मिन् सन्दर्भे इत्युक्ते कस्यापि योग्यता अस्माभिः न ज्ञायते। उपस्थितेषु मध्ये गानकरणे कस्य योग्यता वर्तते इति वयं न जानीमः। कश्चित् एतेषु मध्ये गायति इति अन्यत्र प्रसिद्धिरपि नास्ति। तर्हि किं कुर्मः इत्युक्ते वयम् इत्थं चिन्तयामः, तत्र उपस्थितानां मध्ये कस्यापि आकाङ्क्षा अस्ति वा इति। किं पृच्छामः, भोः भवतां मध्ये कश्चित् गातुम् इच्छति वा इति प्रष्टव्यम्। मङ्गलपद्यं गातुम् अत्र कश्चन अवकाशो वर्तते, युष्माकं मध्ये कश्चित् इच्छावान् अस्ति वा इति। तर्हि कश्चन देवदत्तः उत्तिष्ठति, मम तु कुत्रचित् गानं कर्तव्यम् इति बहुकालात् इच्छा वर्तते वा, तर्हि अत्र तस्य अवकाशो वर्तते इति वयं वदामः। यतोहि अस्माकं किमपेक्षते, मङ्गलपद्यगानम् इति इदं प्रधानं, तन् निर्वोढव्यमस्ति। तस्य तु कुत्रचित् गानं कर्तव्यम् इति कस्यचित् देवदत्तस्य इच्छा वर्तते। अस्तु, अत्रैव भवतु तस्य विनियोगः, उभयाकाङ्क्षया विनियोगः। समीचीनं वा? तर्हि उभयाकाङ्क्षया तस्य आकाङ्क्षामात्रेण विनियोगो न भवति। योग्यता अस्ति वा इति ज्ञातव्यं खलु। अवश्यं योग्यतापि स्यात् इत्यालोच्य तस्य विनियोगं करिष्यामः। इतः परं स्थानप्रमाणं, स्थानप्रमाणविषये एवं चिन्तनीयम्। इदानीं पश्यन्तु, योग्यता न ज्ञायते, वाक्यं न श्रुतं, कस्यापि इच्छापि नास्ति, तथापि इदानीं मङ्गलपद्यं कश्चित् गायेत् खलु, अवश्यं केनचित् गेयमेव भवति। तर्हि किं कुर्मः, ये उपस्थिताः भवन्ति तेषु मध्ये कस्यचित् आकाङ्क्षाम् उत्थापयामः। उत्थित आकाङ्क्षा नास्ति चेत् आकाङ्क्षायाः उत्थापनं कर्तव्यं, प्रेरयितव्यं। केनचित् गेयं कः गास्यति, त्वं भव इति एकैकस्य प्रेरणं कृत्वा उपस्थितेषु मध्ये कस्यचित् देवदत्तस्य वा कस्यचित् आकाङ्क्षाम् उत्थाप्य किं कर्तव्यं, परस्परान्वयं कृत्वा अनन्तरं योग्यतां परिकल्प्य। यदि योग्यता परिकल्पयितुं न शक्यते तर्हि विनियोगो न भवत्येव। तदपि अवगन्तव्यं, योग्यतां परिकल्प्य इति किमर्थं वक्तव्यम् इति चेत्, यदि यत्र योग्यता परिकल्पनं न भवति तर्हि श्रुतिः कल्पयितुं न शक्यते। कश्चित् अहं गायामि इति वदति, अस्तु तर्हि किञ्चित् गीयतां पश्यामः। यदा गानम् आरब्धं तेन अत्यन्तम् अपस्वरः श्रूयते, अस्तु तर्हि योग्यता अस्ति इति वक्तुं शक्यते वा? योग्यता नास्ति तव नाम तत्र उपरि उच्यते चेत् अस्माकमेव अपमानः भविष्यति। तस्मात् तव कृते अनुज्ञा दातुं न शक्यते। एवञ्च योग्यतां कल्पयितुं वयं शक्नुमश्चेत् योग्यतां कल्पयिष्यामः। योग्यता यदि कल्पयितुं न शक्यते तर्हि विनियोगो न भवति। आकाङ्क्षा वर्तते, उभयाकाङ्क्षा वर्तते इति कृत्वा यस्य कस्यापि विनियोगो भवति वा? न भवति। उपस्थितिरस्ति इति कृत्वा यस्य कस्यापि आकाङ्क्षा उत्थापयितुं शक्यते वा? न शक्यते। तस्मात् इदं सर्वं किमर्थं वदामि इत्युक्ते, पूर्वं प्रमाणं प्रकल्प्यैव उत्तरोत्तरप्रमाणानां विनियोजकत्वं निरूपणीयम्, अन्यथा अयुक्तं भविष्यति इति लोके एतादृश उदाहरणद्वारा दृश्यते। इतः परं समाख्यायाः विषये वक्तव्यं, तद् मास्तु। किमपि कथनापेक्षया मया किमर्थम् एतावत् उक्तम् इत्युक्ते, लोकव्यवहारसिद्धाः इमे न्यायाः भवन्ति। न तु केवलं परिभाषया एवं किञ्चित् आज्ञारूपेण यदि तत्र प्राबल्यदौर्बल्यभावः कल्प्यते इति तु न। लोकव्यवहारसिद्धाः एव इमे न्यायाः अङ्गाङ्गिभावनिर्णयाय भगवता जैमिनिना निरूपिताः सन्ति। तदेव सूत्रं श्रुतिलिङ्गवाक्यप्रकरणस्थानसमाख्यानां समवाये पारदौर्बल्यम् अर्थविप्रकर्षात् इति सूत्रेण उत्तरोत्तरप्रमाणानां पूर्वपूर्वप्रमाणप्रकल्पनद्वारा विनियोजकत्वम् इति भगवता जैमिनिना निरूपितमस्ति। इदानीम् एतत् सर्वं किञ्चिदिव मनसि निधाय, यदि भवन्तः अस्य निरूपणस्य अर्थावगमं कुर्वन्ति तर्हि कश्चित् आस्वादो भवति। किमपि उच्यते इति न, तत्र कश्चन लोकसम्बन्धः वर्तते,
तदनुसारेण शास्त्रीय विषये अंगांगिभावनिर्णयं कर्तुं कथम् उपयोगः क्रियते इति तु इदानीं शास्त्रीयेषु कर्म सम्बन्धिषु पदार्थेषु वयं प्रविश्य तत्र चिन्तनं करिष्यामः। इदं मनसि यदि भवति तर्हि मम बोधने सौकर्यमस्ति। सेयं श्रुतिः लिंगादिभ्यः प्रबला, ज्ञायते खलु? लिंगापेक्षया श्रुतिः प्रबला। लिंगादिषु किमर्थं प्रबला इति वदति। लिंगादिषु न प्रत्यक्षो विनियोजकशब्दोऽस्ति किन्तु कल्प्यः। लिंगादिप्रमाणेषु साक्षात् विनियोजकशब्दो न श्रूयते किन्तु कल्प्यते। यथा अहम् उदाहरणं, पूर्वोक्तम् उदाहरणं पुनः पुनः श्रावयामि। बर्हिर्देवसदनं दामि इत्ययं मन्त्रः। अयं मन्त्रः बर्हिर्लवने, लवनं नाम छेदनं, लूङि छेदने, बर्हिर्लवने अयं मन्त्रः विनियुज्यते। इत्युक्ते बर्हिर्लवनकाले अयं मन्त्रः वक्तव्यः इति निश्चीयते। तत्र श्रुतिः कल्पनीया। बर्हिर्देवसदनं दामि इति बर्हिच्छेदनं कुर्यात् इति श्रुतिः कल्पनीया, अथवा बर्हिर्लवनं भावयेत् इत्येवं श्रुतिः कल्पनीया इति वदामः। किमर्थं कल्पनीया इत्युक्ते तत्र प्रत्यक्षो विनियोजकशब्दो नास्ति। मन्त्रस्य साक्षात् विनियोजकशब्दः यदि वर्तते तर्हि वयं लिङ्गस्य अपेक्षां न कुर्मः, परन्तु लिङ्गस्य अपेक्षा अस्माभिः कुतः कृता इत्युक्ते प्रत्यक्षविनियोजकशब्दो नास्ति। तस्मात् अस्माभिः मन्त्रस्य अर्थं परीक्ष्य कुत्र अयं मन्त्रः विनियोक्तव्यः इति निश्चित्य तदनुसारेण श्रुतिं प्रकल्प्य विनियोगं कुर्मः इति। तथा च यत्र लिङ्गेन विनियोगः क्रियते तत्र श्रुतिं प्रकल्प्य खलु विनियोगो भवति। यत्र च यस्मिन् विषये लिङ्गं श्रुतिश्च भिन्नभिन्नविषये भवति तादृशस्थले लिङ्गं यदा श्रुतिं प्रकल्प्य विनियोगं करोति ततः पूर्वमेव प्रत्यक्षा श्रुतिः विनियोगं करोति इति कृत्वा श्रुतेः प्राबल्यम् इत्युच्यते। अयं ग्रन्थकारः प्रथमतः प्राबल्यं निरूपयति, अनन्तरं लिङ्गविषये वदिष्यति। अयम् अस्माकं क्लेशः। लिङ्गं नाम किम् इत्येव नोक्तं एतावता, ततः पूर्वमेव लिङ्गापेक्षया श्रुतिः प्रबला इति वदति। श्रुतेः लिङ्गापेक्षया कथं प्राबल्यम् इति मया निरूपणीयं चेत् लिङ्गं नाम किम् इति प्रथमतः मया वक्तव्यम्। अत एव मया प्रथमतः अस्य व्याख्यानं कृतम्। इदानीं पश्यामः। यावच्च तैर्विनियोजकशब्दः कल्प्यते तावत् प्रत्यक्षया श्रुत्या विनियोगस्य कृतत्वेन तेषां कल्पकत्वशक्तेर्व्याहतत्वात्। अस्याः पङ्क्तेः अर्थो वक्तव्यश्चेत् मया एकम् उदाहरणं स्वीकृत्य वक्तव्यम्। तदेव उदाहरणम् अद्य निरूपयामि। अत एव ऐन्द्रियाः लिङ्गात् न इन्द्रोपस्थानार्थत्वं किन्तु ऐन्द्रिया गार्हपत्यमुपतिष्ठते इत्यत्र गार्हपत्यमिति द्वितीया श्रुत्या गार्हपत्योपस्थानाङ्गत्वम् उपस्थानार्थत्वम् इति लिखितम्। अस्य तात्पर्यं निरूपयामि। पश्यन्तु, ऐन्द्रीमन्त्रः इति कश्चन मन्त्रो विद्यते। कदाचन स्तरीरसि नेन्द्रसश्चसि दाशुषे इत्यादि कश्चन मन्त्रः अयं ऋङ् मन्त्रो भवति। अयं मन्त्रः कुत्र विनियोक्तव्यः इति शंका भवति। तदानीं वयं लिङ्गं परीक्ष्य कथं निर्णयं कुर्मः इत्युक्ते अयं मन्त्रः किं प्रतिपादयति इति दृष्ट्वा तदनुसारेण निर्णयं कर्तुं प्रयत्नं कुर्मः। तथा च कदाचन स्तरीरसि नेन्द्रसश्चन दाशुषे इत्यादि मन्त्रः वर्तते खलु। इदानीं तस्य मन्त्रस्य पूर्णार्थो न अपेक्षते अस्माकं, एतावन्मात्रं प्रकृते अपेक्षते। अयं मन्त्रः इन्द्रस्य प्रकाशकः वर्तते। इन्द्रदेवताकः अयं मन्त्रः। इन्द्रदेवताकः अयं मन्त्रः। अयं मन्त्रः इदानीं दर्शपूर्णमासप्रकरणे अस्ति। तर्हि दर्शपूर्णमासप्रकरणे इन्द्रसम्बन्धिनी या क्रिया, तस्यां क्रियायां मन्त्रस्य विनियोगः कर्तव्यः इति अनेन मन्त्रलिङ्गेन ज्ञायते। तर्हि एका श्रुतिः आगच्छति, ऐन्द्रिया गार्हपत्यमुपतिष्ठते इति। अत्र अस्माकं शंका भवति। ऐन्द्रिया मन्त्रेण गार्हपत्यमुपतिष्ठते। गार्हपत्यम् इति शब्दस्य कोऽर्थः? गार्हपत्य अग्निः इत्यर्थः।
उपतिष्ठते इति एका क्रिया। उपस्थानं नाम समीपगमनम् इत्यर्थः। तर्हि गार्हपत्याग्नेः समीपगमनं काले ऐन्द्रीमन्त्रो वक्तव्यः इति अनेन ब्राह्मणवाक्येन अस्माकं प्रतीयते। ऐन्द्रिया गार्हपत्यमुपतिष्ठते इति वाक्यम्। इदं ब्राह्मणवाक्यम्। अनेन ब्राह्मणवाक्येन किं क्रियते इत्युक्ते ऐन्द्रीमन्त्रस्य विनियोगः क्रियते। ऐन्द्रीमन्त्रो नाम कः मन्त्रः? कदाचन स्तरीरसि इत्यादि ऋङ्मन्त्रः। अयं मन्त्रः ऐन्द्रीमन्त्रः इति कुतः उच्यते इत्युक्ते इन्द्रप्रकाशकः अयं मन्त्रः, इन्द्रदेवताको मन्त्रः इति कृत्वा ऐन्द्रीमन्त्रः इत्युच्यते। अस्तु, तर्हि ऐन्द्रिया गार्हपत्यमुपतिष्ठते इति वाक्यं किं वदति इति चेत् ऐन्द्रीमन्त्रेण गार्हपत्योपस्थानं कर्तव्यम् इति वदति। इत्युक्ते ऐन्द्रीमन्त्रम् उक्त्वा गार्हपत्याग्नेः समीपगमनम् इति क्रिया अनुष्ठेया, गार्हपत्योपस्थानम् इति क्रिया अनुष्ठेया इति ब्राह्मणवाक्येन साक्षात् बोध्यते किल। एवं यदा बोध्यते तदा वयं मन्त्रलिङ्गं दृष्ट्वा मन्त्रस्य अन्यत्र विनियोगं नैव कर्तुं प्रभवामः इति। इत्युक्ते मन्त्रस्य लिङ्गं परीक्ष्य यदि विनियोगः अस्माभिः क्रियेत तर्हि कुत्र क्रियेत इत्युक्ते इन्द्रोपस्थाने विनियोगः क्रियेत। इन्द्रोपस्थानमपि तत्र कर्तव्यं, गार्हपत्योपस्थानमपि तत्र कर्तव्यम्। इदानीं सामान्यतः मन्त्रस्य अर्थं पश्यामश्चेत् अयं मन्त्रः इन्द्रोपस्थानकाले वक्तव्यः, इन्द्रदेवता उपस्थानकाले अयं मन्त्रो वक्तव्यः इति खलु प्रतीयते। सत्यं, तथैव प्रतीयते। तर्हि कथं तथैव क्रियते वा? न क्रियते। कुतः तथा न क्रियते इत्युक्ते श्रुति साक्षात् वदति किल, ऐन्द्रिया गार्हपत्यमुपतिष्ठते इति। ऐन्द्रीमन्त्रेण इन्द्रोपस्थानं कर्तव्यम् इति अस्माभिः कल्पयितुं न शक्यते, यतोहि ऐन्द्रिया गार्हपत्यमुपतिष्ठते इति। अत्र अस्मिन् ब्राह्मणवाक्ये गार्हपत्यम् इति द्वितीया वर्तते। गार्हपत्यपदोत्तरं द्वितीया विभक्तिः श्रूयते। सा द्वितीया विभक्तिः किं वदति? गार्हपत्योपस्थानम् अङ्गी इति वदति। किं प्रति? मन्त्रं प्रति। तर्हि मन्त्रः अङ्गम् इति ज्ञायते। तथा च ऐन्द्रीमन्त्रः गार्हपत्योपस्थानस्य अङ्गम् इति तु साक्षात् श्रुत्या विनियोगः क्रियते। अस्यां दशायां मन्त्रेण विनियोग मन्त्रलिङ्गेन विनियोगः नैव कर्तुं शक्यते। तथा च अत्र लिङ्गेन विनियोगो न भवति, लिङ्गस्य दुर्बलत्वात्। कुतः दुर्बलम् इति चेत् लिङ्गेन विनियोगः कर्तव्यश्चेत् कथं विनियोगः कर्तव्यः? लिङ्गं श्रुतिं कल्पयित्वा विनियोगं करोति इति वक्तव्यम्। तर्हि यदा मन्त्रस्य लिङ्गं दृष्ट्वा इत्युक्ते मन्त्रस्य अर्थबोधनसामर्थ्यरूपं लिङ्गं दृष्ट्वा, लिङ्गं नाम किं? शब्दनिष्ठम् अर्थबोधनसामर्थ्यं लिङ्गम्। इदमेकं लिङ्गं, द्विविधं लिङ्गमस्ति इत्युक्तं। शब्दगतं लिङ्गम्, अर्थगतं लिङ्गम् इति द्विविधं वर्तते। तत्र शब्दगतं लिङ्गं नाम किम् इत्युक्ते शब्दस्य अर्थबोधनसामर्थ्यं। मन्त्रो नाम कश्चन शब्दः, शब्दो नाम वाक्यं। मन्त्रः यमर्थं बोधयति तादृश अर्थबोधने मन्त्रस्य यत् सामर्थ्यमस्ति तदेव मन्त्रलिङ्गम् इत्युच्यते। इदं च मन्त्रलिङ्गं कदा श्रुतिं कल्पयित्वा विनियोजकं स्यात् इत्युक्ते तत् विरुद्धे विषये यदा प्रत्यक्षा श्रुतिर्नास्ति तदा एव। तथा च ऐन्द्रिया कदाचन स्तरीरसि नेन्द्रसश्च दाशुषे इति अयं ऋङ्मन्त्रः स्वस्य इन्द्रोपस्थानाङ्गत्वेन रूपेण विनियोगं कदा कुर्यात् इत्युक्ते ऐन्द्रीमन्त्रेण इन्द्रोपस्थानं कर्तव्यम् इत्येवं श्रुतिं प्रकल्प्यैव विनियोगं कुर्यात्। तर्हि मन्त्रः यदा श्रुतिं कल्पयितुं मन्त्रगतं लिङ्गं यदा श्रुतिं कल्पयितुम् उद्यमं करोति ततः प्रागेव प्रत्यक्षा श्रुतिः अस्मान् बोधयति ऐन्द्रिया गार्हपत्यमुपतिष्ठते। तर्हि प्रत्यक्षया श्रुत्या विनियोगस्य कृतत्वादेव मन्त्रेण श्रुतिकल्पनम् इतः परं कर्तुं न शक्यते। कुतः न शक्यते? कल्पने आकांक्षा एव मूलं भवति। यदि आकांक्षा न भवति तर्हि कल्पनं कर्तुं न शक्यते।
कल्पना मूलस्य उच्छेदो भवति इत्युच्यते। प्रत्यक्षया श्रुत्या कल्पना मूलोच्छेदो भवति। कल्पना मूलोच्छेदः इति एकः बाधः। बाधो द्विविधः। प्रमेयापहारलक्षणः कल्पना मूलोच्छेदलक्षणः इति अग्रे वक्ष्यते। अस्मिन् ग्रन्थे सर्वं नास्ति, अन्यत्र उच्यते। अस्तु, प्रकृते किं भवति इत्युक्ते लिंगेन श्रुतिः कल्पनीया खलु। तत् कदा कल्पयितुं शक्यते? आकांक्षा विद्यते चेत्। का सा आकांक्षा? अयं मन्त्रः कस्य क्रिया कस्याः क्रियायाः अङ्गम् इत्याकांक्षा। मम अङ्गी कः इत्याकांक्षा। अहं कस्य अङ्गभूतः इत्याकांक्षा। एवञ्च ऐन्द्रियमन्त्रः कस्याः क्रियायाः अङ्गम् इति इयम् आकांक्षा तिष्ठति चेत् तया आकांक्षया काचन श्रुतिः कल्पयितुं शक्यते। मन्त्रलिङ्गानुसारेण ऐन्द्रियमन्त्रेण इन्द्रोपस्थानं कर्तव्यम् इत्येवं श्रुतिं कल्पयेम। अकल्पयिष्यत् श्रुतिः। कदा श्रुतिम् अकल्पयिष्यत्? कदा? यदि प्रत्यक्षा श्रुतिः न भविष्यत्। परन्तु अस्ति खलु प्रत्यक्षा श्रुतिः। तस्मात् प्रत्यक्षा श्रुतिः किं करोति इत्युक्ते कल्पना मूलभूतायाः आकांक्षायाः उच्छेदं करोति। तस्मात् लिंगेन श्रुतिकल्पनमेव न संभवति। तस्मात् लिंगं बाध्यते। एतावान् विषयः तत्र वक्तव्यः। इदानीं पुनः पंक्तिं पठामि। लिंगादिषु न प्रत्यक्षो विनियोजकः शब्दोऽस्ति किन्तु कल्प्यः। यावच्च तैः विनियोजकः शब्दः कल्प्यते। तैः इत्युक्ते इदानीम् ऐन्द्रिया कदाचन स्तरीरसि इत्यस्मिन् मन्त्रे विद्यमानेन लिंगेन लिंगादिना मन्त्रगतलिंगेन विनियोजकः शब्दः ऐन्द्रियमन्त्रेण इन्द्रोपस्थानं कर्तव्यम् इत्येवं विनियोजकः शब्दः कल्प्यते। तावत् इत्युक्ते ततः पूर्वमेव इत्यर्थः। ततः पूर्वमेव प्रत्यक्षया श्रुत्या कया ऐन्द्रिया गार्हपत्यमुपतिष्ठते इत्यनया श्रुत्या विनियोगस्य कृतत्वेन ऐन्द्रियमन्त्रः गार्हपत्योपस्थानाङ्गम् इत्येवं विनियोगबुद्धेः उत्पादितत्वेन तेषां लिंगादीनां कल्पकत्वशक्तिः श्रुतिकल्पकत्वशक्तिः शक्तेः व्याहतत्वात् शक्तिः नष्टा भवति, बाध्यते इति तत्र अभिप्रायो वक्तव्यः। अत एव ऐन्द्रियाः इत्युक्ते इन्द्रप्रकाशकशक्तिमत्याः कदाचन स्तरीरसि इत्यस्याः ऋचः इत्यर्थः। लिंगात् न इन्द्रोपस्थानार्थत्वम्। लिंगप्रमाणेन अयं मन्त्रः इन्द्रोपस्थानं प्रति अङ्गम् इति तु न निश्चीयते। किन्तु ऐन्द्रिया गार्हपत्यमुपतिष्ठते इत्यत्र गार्हपत्यम् इति द्वितीया श्रुत्या गार्हपत्योपस्थानाङ्गत्वम् अर्थत्वमेव निश्चीयते इति जातम्। ततः परं शब्दसामर्थ्यं लिंगम्। अत्र शब्दसामर्थ्यम् इति लिखितं। वस्तुगत्या सामर्थ्यं लिंगम् इत्येव वक्तव्यम्। सामर्थ्यं सर्वभावानां लिंगमित्यभिधीयते इत्युक्तम्। केवलं शब्दस्यैव सामर्थ्यं लिंगम् इति न। शब्दस्य वा अर्थस्य वा सामर्थ्यं लिंगम्। अर्थसामर्थ्यं नाम कस्यचित् वस्तुनः सामर्थ्यं। मया उक्तं किल, स्वधिति नावद्यति, घृते आज्येन स्रुवेण आवद्यति, हस्तेन आवद्यति इत्यादि स्थले स्रुवहस्तादीनां पदार्थानां शक्तिं दृष्ट्वा योग्यतां दृष्ट्वा यत्र निर्णयः क्रियते तत्र इति तदपि लिंगमेव। तत्र शब्दस्य सामर्थ्यं न, पदार्थस्य वस्तुनः सामर्थ्यं। तर्हि उभय साधारण्येन कथं लक्षणं वक्तव्यं? सामर्थ्यं लिंगम् इत्येव, शब्दसामर्थ्यं लिंगम् इति न। यत्र श्रुतिः भवति तत्र सर्वत्र लिंगं भवति इति वक्तुं शक्यते वा इति अवश्यं वक्तुं शक्यते। तद्विषये अनन्तरं वदिष्यामि। इमं प्रश्नं श्वः निरूपयिष्यामि। तत्र इतोपि कश्चन विशेषांशः वक्तव्यः। एवञ्च सामर्थ्यं सर्वशब्दानां लिंगमित्यभिधीयते इत्युक्तं खलु। तत्र शब्दानाम् इति न, सामर्थ्यं सर्वभावानां लिंगमित्यभिधीयते इत्युक्तं। तत्र सामर्थ्यं रूढिरेव, शब्दगतं सामर्थ्यमेव एतैः लिख्यते। बालकानां कृते इति मत्वा तथा लिख्यते। सामर्थ्यं रूढिरेव। शब्दगतं सामर्थ्यं नाम रूढिः, रूढा शक्तिः, रूढा शक्तिः न रूढिरूपा शक्तिः। तेन समाख्यातः अस्याः भेदः।
इतः समाख्या इति अग्रे कश्चन प्रमाणविशेषः आयास्यति। समाख्या नाम का इत्युक्ते समाख्या नाम यौगिकशब्दः इत्युच्यते। तत्र शब्दगतः योगशक्तिः सा समाख्या इत्युच्यते। शक्तिः इत्युक्ते शब्दस्य अर्थबोधनसामर्थ्यं शक्तिः इत्युच्यते। इयं शक्तिः द्विधा निरूप्यते शास्त्रेषु। योगो रूढिश्च इति। योगो नाम अवयवशक्तिः, रूढिर्नाम समुदायशक्तिः इति। अवयवार्थम् अपरीक्ष्यैव अवगन्तुं शक्या या शक्तिः सा रूढिः इति उच्यते। एवञ्च प्रसिद्धार्थबोधने यत् सामर्थ्यं तत् रूढिः इति उच्यते। एवं बहुधा रूढेः स्वरूपं निरूपयितुं शक्यते। तद् इदानीं लिङ्गम् इत्यनेन रूढिरूपं सामर्थ्यम् उच्यते। तेन समाख्यातः अस्याः भेदः। यौगिकशब्दसमाख्यातो रूढ्यात्मकलिङ्गशब्दस्य भिन्नत्वात्। एतस्मिन् विषये समयो जातः, श्वः निरूपयिष्यामि। अथवा 5 निमेषाः वर्तन्ते, इदम् उक्त्वा समापयामि। सामर्थ्यं नाम रूढिरेव इत्युक्तम्। किमर्थं तथा उच्यते इत्युक्ते पूर्वोक्तम् उदाहरणमेव स्वीकृत्य अहं निरूपयामि। पश्यन्तु, ऐन्द्रीमन्त्रः अस्ति। ऐन्द्रीमन्त्रस्य इन्द्रप्रकाशने सामर्थ्यमस्ति। कुतः तथा सामर्थ्यमस्ति इत्युक्ते तत्र इन्द्रशब्दो वर्तते। परन्तु श्रुतिः ब्राह्मणवाक्यं किं कृतं, ब्राह्मणवाक्यं किम् अकरोत् इत्युक्ते इन्द्रप्रकाशनशक्तिमतीम् इमां ऋचं गार्हपत्योपस्थानाङ्गत्वेन विनियोगम् अकरोत्। ब्राह्मणवाक्यं किम् अकरोत्? इन्द्रप्रकाशनशक्तिमत्याः अस्याः ऋचः गार्हपत्योपस्थानाङ्गत्वेन विनियोगम् अकरोत्। तर्हि इदानीं कः क्लेशो जातः? मन्त्रस्य यत्र प्रयोगः क्रियते सा तया क्रियया सह सम्बन्धो नास्ति इति जातम्। गार्हपत्योपस्थानं नाम कश्चन अग्निः। तर्हि अग्निः खलु अनेन मन्त्रेण प्रकीर्तनीया, न तु इन्द्रः। तर्हि किं कर्तव्यम् इत्युक्ते तदनुसारेण विनियोगानुसारेण मन्त्रस्य अर्थः लक्षणया वर्णनीयः इति निश्चीयते। यदा विनियोगः क्रियते, विनियोगस्तु प्रथमतः श्रुत्या कृतः, तर्हि विनियोगानुसारेण इदानीं मन्त्रस्य अर्थो वक्तव्यः। तथा च वयं किं करिष्यामः? अगत्या लक्षणामाश्रित्य इन्द्रशब्दस्य गार्हपत्याग्नौ लक्षणा अथवा अवयवार्थः स्वीकर्तव्यः। लक्षणा स्वीकर्तव्या अथवा अवयवार्थः स्वीकर्तव्यः। अवयवार्थोऽपि स्वीकर्तुं शक्यते। इन्द्रशब्दः वस्तुगत्या रूढिं पश्यामश्चेत् इन्द्रशब्दस्य देवताविशेषे रूढिरस्ति। तां रूढिम् इदानीं वयं न गृह्णीमः, किन्तु अवयवार्थं स्वीकृत्य इन्द्रधातु खलु तस्य प्रकाशनरूपः अवयवार्थो धात्वर्थो वर्तते। तर्हि धात्वर्थदृष्ट्या अग्नौ अपि अग्निरपि प्रकाशकः इति कृत्वा अग्निबोधकत्वम् अस्य शब्दस्य कथञ्चित् आनेतुं शक्यते, कोऽपि क्लेशो नास्ति। तदनुसारेण मन्त्रस्य अर्थं स्वीकृत्य वयं निरूपयामः इति वर्तते। परन्तु इदानीम् अवयवार्थं स्वीकृत्य वयं मन्त्रं योजयामः, परन्तु अयम् अवयवार्थः लिङ्गम् इति नोच्यते। इदानीं मन्त्रस्य लिङ्गम् अस्माभिः परित्यक्तम् इति खलु। श्रुत्यनुसारेण अस्य मन्त्रस्य लिङ्गं परित्यक्तम् इति वदामः। कथं लिङ्गं परित्यक्तम् इत्युक्ते इन्द्रशब्दस्य देवताविशेषे रूढिरस्ति, सा रूढिः परित्यक्ता इत्यर्थः। कुतः? रूढिरूपं यत् सामर्थ्यं तदेव लिङ्गम् इत्युच्यते। तर्हि इन्द्रशब्दस्य रूढ्या इन्द्रदेवताप्रकाशकत्वम् इदानीम् अस्माभिः न गण्यते किल, तस्मात् तत्र रूढिर्बाधिता इत्युच्यते। तदेव अत्र उच्यते सामर्थ्यं रूढिरेव इति। यदि रूढिरूपं सामर्थ्यं रूढार्थः अस्माभिर्न गृह्यते तर्हि लिङ्गानुसारेण विनियोगो न कृतः इत्यभिप्रायः। समाख्यातो भेदस्तु स्पष्ट एव, तत् वक्तव्यं चेत् प्रथमतः समाख्या इति वक्तव्यम्। अतः इदानीं तद्विषये नोच्यते मया। समाख्यानिरूपणकाले पुनः इदं वदिष्यामि। एवम् इदमपि उक्त्वा समापयामि। रूढिरूपं सामर्थ्यमेव स्वीकृत्य लिङ्गं विनियोगं करोति इति किमर्थं वक्तव्यं? रूढिरेव लिङ्गम् इति किमर्थं वक्तव्यम् इत्युक्ते तस्य उपयोगः कश्चन वर्तते। यथा बर्हिर्देवसदनं दामि इति मन्त्रस्य विषये मया उक्तं खलु। अयं मन्त्रः कुत्र विनियुज्यते इत्युक्ते बर्हिर्लवने विनियुज्यते इति।
बर्हिषः लवने अस्य मन्त्रस्य विनियोगो भवति। कथं भवति? मन्त्रलिङ्गानुसारेण विनियोगो भवति। मन्त्रलिङ्गं नाम मन्त्रस्य अर्थप्रकाशनसामर्थ्यं। तदानीं कश्चित् पृच्छति बर्हिशब्दस्य उलपराजिरूपं तृणमप्यर्थः अन्यदपि तृणमर्थः दर्भविशेषः अपि अर्थः। दर्भाः अपि बर्हिशब्दस्य अर्थः, उलपराजिरूपं तृणान्तरमपि बर्हिशब्दस्य अर्थः। समीचीनं? तर्हि बर्हिशब्दस्य अर्थद्वयमस्ति। एकं इत्युक्ते अर्थद्वये तस्य प्रयोगः उपलभ्यते। उलपराजिष्वपि प्रयोगः अस्ति, दर्भास्वपि प्रयोगः अस्ति। तर्हि दर्भायाः लवने, दर्भाणां लवने अस्य मन्त्रस्य विनियोगो वा उलपराजिलवनेपि अस्य मन्त्रस्य विनियोगो भवति वा इत्युक्ते दर्भलवने, दर्भाणां लवने एव अस्य मन्त्रस्य विनियोगो भवति, न तु उलपराजिरूपमन्त्रस्य उलपराजिशब्दवाच्यानां तृणानां विनियोगे छेदने अस्य मन्त्रस्य विनियोगो न भवति। कुतः इत्युक्ते सः तत् तृणं बर्हिशब्दस्य मुख्यार्थो नास्ति, तत्र रूढिर्नास्ति। यद्यपि प्रयोगो वर्तते, तृणान्तरे अपि बर्हिशब्दस्य प्रयोगः अस्ति, परन्तु रूढिर्नास्ति। रूढिः कुत्र अस्ति? बर्हिष्येव रूढिरस्ति। बर्हिशब्देन उच्यमाने कस्मिंश्चित् तृणविशेषे, याज्ञिकैः उच्यमाने कस्मिंश्चित् तृणविशेषे एव तस्य रूढिरस्ति। तर्हि यस्मिन् तृणविशेषे बर्हिशब्दस्य रूढिरस्ति, तस्य तृणस्य लवनकाले एव अयं मन्त्रो वक्तव्यः, न तु यस्य कस्यापि अन्यस्य तृणस्य। यद्यपि तत्र प्रयोगः स्यात् शब्दस्य, परन्तु रूढिर्नास्ति इति। तथा च लिङ्गेन विनियोगः यत्र भवति तत्र इदं वक्तव्यं, लिङ्गं नाम रूढिरूपं सामर्थ्यमेव। यदि तथा नोच्येत तर्हि अन्यस्मिन् यस्मिन् कस्मिन्नपि अर्थे तस्य लिङ्गेन विनियोगो भवेत्। अतः यतः रूढिरूपं सामर्थ्यमेव लिङ्गम् इत्युच्यते, तस्मात् बर्हिर्देवसदनं दामि इति मन्त्रस्य किमुक्तं बृहीवृद्धौ इति उभयत्र एवं बृहीवृद्धौ इति धातोः निष्पन्नः शब्दः बर्हिशब्दः इति। योगस्तु भवति। तैः किम् उच्यते इत्युक्ते तृणान्तरे अपि योगो भवति, परन्तु रूढिर्नास्ति किल इति। रूढिस्तु कुत्र भवति? तृणविशेषे एव भवति। तस्मात् तस्य तृणविशेषस्य, याज्ञिकप्रसिद्धस्य तृणविशेषस्य लवनकाले, छेदनकाले एव अयं मन्त्रः प्रयोक्तव्यः इति तु लिङ्गेन निश्चीयते इति लिङ्गनिरूपणं जातम्। एतावता अद्य उपसंहरामि। नमस्कारः, श्वः मिलामः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतार वरिष्ठाय रामकृष्ण